सर्वेभ्यः प्रणामाः निवेद्यन्ते। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। लक्ष्यलक्षणे व्याकरणम् इति कार्यशालायाः तृतीये दिने भवतां समेषामपि स्वागतं व्याहरामि। अद्य शब्दस्य प्रयोगे धर्मः उत शब्दस्य ज्ञाने धर्मः इति विचारः, व्याकरणशब्दस्य कः पदार्थः इति विचारः, तत्रैव लक्ष्यलक्षणे व्याकरणम् इति विचारः अपि आगच्छति। सः विचारः अद्य अस्माभिः स्पृश्यते। पश्चात् अस्माकं व्यवहारवेलायां प्रमादवशात् शब्देषु केचन दोषाः सम्भवन्ति। तत्र विशिष्टान् शब्दान् चित्वा तेषां दोषाणां परिहारः कथं कर्तव्यः इत्यादि विषयकचिन्तनमपि कुर्मः। अद्यतन पाठारम्भात् प्राक् ह्यस्तनपाठस्य विषये विद्यमानं संशयं किञ्चित् निवारयितुम् इच्छामि। तत्र अस्माकं वाट्साप् समूहे प्रश्नः आगतः, 20 जनाः इत्यादौ तत्र संशयः वर्तते, पुनरपि तत् प्रकरणं निरूप्यताम् इति। 5 अथवा 10 निमेषेषु तत् प्रकरणं निरूप्य अद्यतन पाठाय अवसरं प्रकल्पयामि। संस्कृतेतरभाषासु संख्याविषये एकरूपव्यवहारः वर्तते, अर्थात् संख्याशब्दं संख्येयमेव बोधयति इति। संख्यावाचकत्वेन व्यवहारः बहुधा न क्रियते अन्यभाषासु, अस्माकं मातृभाषासु। अतः संख्येयत्वेन संख्यात्वेन उपस्थितिं वयं साक्षात् कर्तुं क्लेशम् अनुभवामः। मनोजवर्यः प्रायः इदानीं प्रविष्टः, तेनैव प्रश्नः कृतः आसीत्। आङ्ग्लभाषायां 20 पीपल् इति वदामः चेदपि 20 इति पदं परिशीलयामः चेत् संख्यां बोधयति इति भाति, परन्तु संख्येयमेव बोधयति। तत्र 20 पीपल् कति जनाः सन्ति इति वा चेत् तदा 20 इति केवलं वा उत्तरं दीयते अस्माभिः। एवञ्च तत्रापि संख्येयवाचकत्वमेव, परन्तु संख्याशब्दाः इति व्यवहारः वर्तते। तस्मात् अस्माकं कदाचित् भ्रमो भवति, संख्याशब्दाः सदापि संख्यामेव बोधयन्ति इति। संख्याशब्दाः अन्यसामानाधिकरण्येन प्रयुज्यमानाः संख्येयमेव बोधयन्ति। 20 जनाः इति तत्र प्रश्नः इत्थं कृतः। प्रश्नम् एकवारम् अनुवदामि, प्रश्नमनुद्य समाधानं दास्यामि। तत्र परिप्रश्नं करोमि इति प्रश्नः आरब्धः। 20 जनाः इत्यस्मिन् वाक्ये वस्तुविषये संख्येयवाचकं पदं 20 इति, तत् 20 पदं किं वा बोधयति इति प्रश्नः कृतः। तत्र लिङ्गं तु न बोधयति, वचनं कदाचित् बोधयेत् इति विकल्पाः तत्र प्रश्नकर्त्रा प्रदर्शितः अपि वर्तते विकल्पः। तत्र सुन्दरः वृक्षः इत्यत्र सुन्दर इति पदं वृक्षेण सह सामानाधिकरण्येन अन्वयं प्राप्नोति। तत्र सुन्दरशब्दस्यापि सुन्दरत्वविशिष्टवृक्षः इत्येव अर्थः, तथा सत्येव सामानाधिकरण्यं सञ्जायते। तत्र सुन्दरवृक्षः इति वा भवतु, महान् वृक्षः इति वा, सुन्दररामः इति वा भवतु, नीलो घटः इति वा भवतु, नीलशब्दस्यापि नीलत्वविशिष्टम् इत्येव अर्थः। तद्वत् 20 जनाः इत्यत्रापि 20 इति पदं संख्याविशिष्टं जनमेव बोधयति। तदा एव 20 ఈజ్ ఈక్వల్ టు जनाः इति वक्तुं शक्यते। यदा 20 पदं संख्यां केवलं बोधयति तदा जनानां 20, जनानां 20 संख्या इति बोधः, संख्याविशेष्यकः बोधः। यदा संख्यापरिच्छिन्न वस्तुविशेष्यकम् अर्थात् संख्येयविशेष्यकः बोधः अपेक्षितः, तदा 20 जनाः इति रूपेण व्यवहरामः इति। तत्र मत्पक्षतः प्रश्नस्य उत्तरम् अहं दत्तवान्। इतोपि पर्टिक्युलर् कस्मिंश्चित् अंशे संशीतिः वर्तते चेत् पृच्छन्तु, परिहृत्य अग्रे गच्छामः।
चिन्तनार्थम् अवकाशः अस्ति। कक्षायाः अन्तेपि एतद्विषये प्रश्नं कर्तुम् अर्हन्ति। तर्हि अहम् अद्यतनपाठाय अवकाशं परिकल्पयामि। एतद्विषयकः प्रश्नः अग्रेपि भवितुमर्हति। नमः सर्वेभ्यः। अद्यतन पाठं स्वीकरोति अरुणाचार्यः। अयं वेदविज्ञानगुरुकुले अधीत्य अत्रैव व्याकरणशास्त्रं पाठयन् वर्तते। सम्प्रति कर्नाटकसंस्कृतविश्वविद्यालय अन्तर्गतत्वेन विद्यावारिधिपदे कार्यं कुर्वन् अस्ति। लक्ष्यलक्षणे व्याकरणम् इति अंशमाश्रित्य सम्प्रति कक्ष्यां स्वीकरोति। तस्य कृते अवकाशः। श्री गुरुभ्यो नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। आचार्येभ्यः नमांसि। अद्यतन कक्षा विषयः वर्तते, कार्यशालायाः विषयः एव लक्ष्यलक्षणे व्याकरणम् इति। एतद् विषयम् अनन्तरं प्रविशामः। ततः प्राक् किञ्चित् वक्तव्यं वर्तते। तत्र शब्दस्य ज्ञाने धर्मः उत प्रयोगे धर्मः इति विषयः स्पष्टव्यः अस्ति। तत्र महाभाष्ये अयं प्रश्नः कृतः, किं पुनः शब्दस्य ज्ञाने धर्मः आहोस्वित् प्रयोगे इति। किमर्थम् एवं पृच्छते इति चेत् तत्र काचित् श्रुतिः वर्तते, एकः शब्दः सम्यक् ज्ञातः सुप्रयुक्तः स्वर्गे लोके कामधुग्भवति। एकं शब्दं यदि सम्यक् जानीमः, एवं तस्य प्रयोगमपि सम्यक् कुर्मः, सः स्वर्गे लोके कामधुग्भवति इति अस्याः श्रुत्याः अर्थः। अत्र उच्यते सम्यक् ज्ञातः शब्दः कामधुग्भवति वा सुप्रयुक्तः शब्दः कामधुग्भवति वा इति। तत्र प्रदीप व्याख्याकारः एवं व्याख्याति, तत्र किं सम्यक् ज्ञातः कामधुग्भवति अर्थात सुप्रयोगात् तस्य सम्यक् ज्ञातत्वम् अस्माभिः अनुमीयते। अयं सम्यक् प्रयोगं कुर्वन् अस्ति नाम सः सम्यक् ज्ञातवान् इत्येव अर्थः। एवं सुप्रयुक्तः कामधुग्भवति वा इत्यपरः। सुप्रयुक्तत्वं कथं ज्ञायते इति चेत् तस्य सम्यक् ज्ञानादेव ज्ञायते। सः यदि सम्यक् ज्ञातवान् तर्हि अयं सुप्रयोगं कर्तुम् अर्हति इत्यर्थः। अस्तु, कः क्लेशः अत्र? ज्ञानस्य किं शब्दस्य ज्ञाने वा धर्मः अथवा प्रयोगे वा धर्मः, कः अत्र विशेषः इति प्रश्नः। तदानीम् उच्यते, भोः ज्ञाने धर्मः इति यदि उच्यते तर्हि अधर्मोऽपि तत्र प्राप्नोति इति। ज्ञाने धर्मः इति उच्यते वा, तर्हि अधर्मः अपि प्राप्यते। भूयानधर्मः प्राप्नोति इति अग्रे उच्यते। कथम् अधर्मः इति चेत् यः शब्दान् जानाति, उदाहरणार्थं गौः इति कञ्चन शब्दं जानाति, सः तस्य अपशब्दान् अपि जानाति। यथा इदानीं गौः इति शब्दं जानाति चेत् गावी, गोणी, गोपोतलिका इत्यादीन् अपशब्दान् अपि जानाति। अतः अपशब्दज्ञानेपि अधर्मः स्यात्। अग्रे गत्वा वदति भूयान् अधर्मः प्राप्नोति इति। अधर्मः अधिकः एव प्राप्नोति। कथम् अधिकः प्राप्नोति इति चेत् साधवः शब्दाः न्यूनाः वर्तन्ते, असाधवः शब्दाः अधिकाः वर्तन्ते। एकैकस्य शब्दस्य बहवः अपभ्रंशाः शब्दाः वर्तन्ते, अपशब्दाः वर्तन्ते। कथम् इति चेत् इदानीम् उदाहरणार्थं गौः इति कञ्चन शब्दं स्वीकुर्मः चेत् तस्यैव अपशब्दाः अनेके वर्तन्ते। गावी, गोणी, गोपोतलिका इत्यादयः गोशब्दस्य अपभ्रंशाः शब्दाः।
इति कृत्वा इदानीम् अधर्मः एव अधिकः स्यात्, धर्मस्तु न्यूनः। एकः एव शब्दः साध्यशब्दः, अपशब्दाः अनेके वर्तन्ते इति कृत्वा भूयान् अधर्मः अत्र प्राप्नोति इति क्लेशः। तर्हि शब्दस्य ज्ञाने धर्मः इति चेत् तथा अधर्मः अपि प्राप्नोति इति अत्र स्थितम्। अस्तु, ज्ञाने धर्मः इति मास्तु, प्रयोगे धर्मः इति अंशं स्वीकुर्मः। प्रयोगे धर्मः इति चेत् तत्र उच्यते आचारे, आचारः नाम आचारे नियमः इति आचारे नियमः, आचारः नाम प्रयोगः इत्यर्थः। प्रयोगे धर्मः इति चेत् तत्र काचित् कथा वर्तते। यदा असुराः, असुराणां शत्रवः देवाः वर्तन्ते, ते एवं वदन्ति, ते सुराः हेलयः हेलयः इति कुर्वन्तः परा बभूवुः इति। हे अरयः इति वक्तव्ये हे अलयः इति तैः प्रयोगः कृतः। तर्हि हे अरयः इति वक्तव्ये अलयः इति कृतं, तैः प्रयोगः कृतः इत्यतः ते परा बभूवुः, पराजयं प्राप्तवन्तः इति। अतः किम् अत्र अधर्मः प्राप्तः, अतः तेषां पराजयः प्राप्तः इति आचार्यनियमः इति पक्षः अत्र स्थितः। आचार्यनियमः इति पक्षः स्थितः। तदुत्तरं प्रश्नः क्रियते, अस्तु तर्हि प्रयोगे, अस्तु प्रयोगे धर्मः भवतु इति चेत् प्रयोगे सर्वलोकस्य इति पुनः आरभ्यते। प्रयोगे धर्मः इति यदि उच्यते तर्हि सर्वोऽपि लोकः अभ्युदयेन युज्येत। इदानीं ये व्याकरणम् अधीत्य प्रयोगं कुर्वन्ति तेषामपि समाना स्थितिः, ये व्याकरणम् अनधीत्य प्रयोगं कुर्वन्ति तेषामपि अभ्युदयः स्यात्। वैयाकरणानाम् अवैयाकरणानां च समाना स्थितिः स्यात्। अस्तु, समाना स्थितिर्भवतु, कश्च इदानीं मत्सरः, किम् आश्चर्यमत्र इति पुनः पृच्छति। सर्वो लोकः अभ्युदयेन युज्यताम्, कः क्लेशः अत्र, कः भवतः मत्सरः इति पक्षिणं प्रति अयं सिद्धान्ती आक्षिपति। अस्तु, यदि प्रयोगे धर्मोत्पत्तिः उच्यते तर्हि सर्वोऽपि लोकः अभ्युदयेन युज्येत इति। अत्र कोऽपि मत्सरः मम नास्ति, परन्तु प्रयत्नस्य अनर्थक्यं भवति इति क्लेशः। प्रयत्नानर्थक्यं तु भवति, फलवता च नाम यत्नेन भवितव्यं, न च प्रयत्नः फलाद् व्यतिरेच्यः इति भाष्यपङ्क्तिः। समीपे पुस्तकमस्ति चेत् उद्घाट्यापि उपविष्टुं शक्नुवन्ति। तत्र कृतप्रयत्नस्यापि फलं समानम्, अकृतप्रयत्नस्यापि समानं फलं चेत् कृतप्रयत्नस्य वैयर्थ्यं स्यात्। यः प्रयत्नं कृत्वा शब्दान् जानाति तस्य प्रयत्नस्य वैयर्थ्यं स्यात् इति अस्य आशयः। प्रयत्नः नाम फलवान् एव भवेत्, प्रयत्नः फलाद् व्यतिरेच्यः न स्यात्। फलवता च नाम यत्नेन भवितव्यं तत्र। इदानीं किं भवति, कृतप्रयत्नस्य अकृतप्रयत्नस्यापि फलं समानं चेत् यः प्रयत्नं करोति तस्य विषये तस्य तु प्रयत्नस्य वैयर्थ्यमेव आपद्येत इति क्लेशः इति तत्र। अस्तु, यः प्रयत्नं कृत्वा साधून् शब्दान् साधूनां शब्दानां प्रयोगं करोति सः अभ्युदयेन योक्ष्यते एव, सः अभ्युदयेन युज्यते, अतः कोऽपि क्लेशः नास्ति खलु इति पुनः प्रश्नं करोति। तदानीम् उच्यते लोके व्यतिरेकः दृश्यते, व्यत्यस्तमपि वयं द्रष्टुं शक्नुमः लोके। कथम् इति चेत् तत्र कृतप्रयत्नाश्च अप्रवीणाः अकृतप्रयत्नाश्च प्रवीणाः इति वर्तते। ये व्याकरणाध्ययनादिकं कृत्वा शब्दान् ज्ञात्वा प्रयोगं कुर्वन्ति ते प्रयोगे अप्रवीणाः भवन्ति, तेषां तथा प्रवीणता न भवति। ये तु
व्याकरणम् अनधीत्येव भवन्ति तेषां तावत् किं प्रयोगे प्रवीणता दृश्यते। काव्यादिकं वा अथवा साहित्यादिकं वा अधीत्य तेषां बहवः प्रयोगाः तैः क्रियन्ते एव। अतः लोके तु एवं दृश्यते कृतप्रयत्नाः अप्रवीणाः अकृतप्रयत्नाश्च प्रवीणाः इति। तर्हि इदानीम् अत्र स्थितं। तर्हि शब्दस्य ज्ञाने धर्मः अथवा प्रयोगे इति प्रश्ने शब्दस्य ज्ञानेपि धर्मोत्पत्तिः नास्ति, प्रयोगेपि धर्मोत्पत्तिः नास्ति इति पक्षः अत्र स्थितः। तर्हि किम् अत्र इति चेत् तदुत्तरं भाष्यकारः वदति, एवं तर्हि नापि ज्ञाने एव धर्मः नापि प्रयोगे एव। तर्हि किम् इति चेत् शास्त्रपूर्वके प्रयोगे अभ्युदयः तत्तुल्यं वेदशब्देन इति। शास्त्रपूर्वके प्रयोगे अभ्युदयः भवति, श्रेयः प्राप्यते। कथं? तत्तुल्यं वेदशब्देन इति। शास्त्रपूर्वकं नाम व्याकरणाध्ययनपूर्वकं यः प्रयोगं करोति सः अभ्युदयेन युज्यते इत्यर्थः, तस्य श्रेयः प्राप्यते इत्यर्थः। कथं? तत्तुल्यं वेदशब्देन इति अत्र कथयति। वेदशब्दाः अपि एवं वदन्ति। किं वदन्ति इति चेत् योग्निष्टोमेन यजते यौ चैनमेवं वेद, योग्निं नाचिकेतं चिनुते यौ चैनमेवं वेद इति। अत्र यौ चैनमेवं वेद यः अग्निष्टोमेन यजते, यौ चैनमेवं वेद यः अग्निं नाचिकेतं चिनुते। अर्थात् अत्र वेदशब्दः इत्यस्य बहुव्रीहिसमासः दर्शनीयः। वेदः शब्दः यस्य, अत्र अन्यपदार्थः यागादिः स्वीक्रियते। तर्हि वेदशब्दः इत्यनेन यागः गृह्यते। वेदः शब्दः यस्य इत्यनेन, यथा मन्त्रादीनां ज्ञात्वा अनुष्ठानं क्रियते, तद्वत् शब्दानामपि प्रकृतिप्रत्ययविभागपूर्वकं ज्ञात्वा प्रयोगः कर्तव्यः। अतः एव अत्र उक्तं शास्त्रपूर्वके प्रयोगे प्रकृतिप्रत्ययविभागपूर्वकं यः प्रयोगं करोति सः अभ्युदयेन भवति, अभ्युदयेन युज्यते इत्यर्थः। तस्य अभ्युदयः भवति इत्यर्थः। तत्तुल्यं वेदशब्देन, वेदशब्दाः अपि एवमेव अभिवदन्ति। यौ चैनमेवं वेद यः अग्निष्टोमेन यजते इति, ज्ञात्वा कर्माणि करोति इत्यर्थः। एवं तत्र अपरमपि वार्तिकम् आह तत्तुल्यं वेदशब्देन इति। तत्तुल्यं वेदशब्देन इत्यस्य वेदशब्दाः नियमपूर्वमधीताः यथा फलवन्तः भवन्ति, एवं यः शास्त्रपूर्वकं शब्दान् प्रयुङ्क्ते सः अभ्युदयेन युज्यते इत्यर्थः। वेदशब्दाः नाम अत्र वेदशब्दः नाम वेदश्च असौ शब्दश्च इति कर्मधारयसमासः कर्तव्यः। वेदशब्दाः नियमपूर्वमधीताः नाम गुरुमुख उच्चारण अनुच्चारणेन ये पठिताः ते फलवन्तः भवन्ति इति उच्यते। सस्वरादिकम् अपि अत्र योजनीयम्। ते यथा फलवन्तः भवन्ति, एवं शास्त्रपूर्वकं व्याकरणाध्ययनपूर्वकं यः प्रकृतिप्रत्ययविभागं ज्ञात्वा शब्दानां प्रयोगं करोति सः अभ्युदयेन युज्यते, सः पुण्यभाक् भवति इत्यर्थः। इति शास्त्रपूर्वके प्रयोगे अभ्युदयः तत्तुल्यं वेदशब्देन इति उक्तम्। तदुत्तरं वदति, अस्तु इदानीं प्रथमपक्षः यः पूर्वमुक्तः सः अत्र स्वीक्रियते। पूर्वं तावत् किमुक्तं, शब्दस्य ज्ञाने धर्मः नास्ति, तथा चेत् शब्दस्य ज्ञाने धर्मं यदि कथयामः तद्वत् अधर्मोऽपि प्राप्नोति अथवा भूयान् अधर्मः प्राप्नोति इति उक्तम्। अस्तु तर्हि प्रयोगे धर्मः भवतु इति चेत् प्रयोगेपि धर्मः न भवति। प्रयोगे धर्मः इति चेत् सर्वोऽपि लोकः अभ्युदयेन युज्येत। कृतस्य प्रयत्नस्य वैयर्थ्यं स्यात् इत्यादिकम् उक्तम्। तर्हि प्रयोगे नास्ति, ज्ञानेपि नास्ति। मध्ये एकं वार्तिकम् उक्तं, शास्त्रपूर्वके प्रयोगे अभ्युदयः तत्तुल्यं वेदशब्देन इत्यनेन शास्त्रपूर्वकं यः प्रयोगं करोति स एव अभ्युदयेन युज्यते इति। एतावान् इदानीं सारांशः उक्तः।
ततः उच्यते अस्तु ज्ञाने एव धर्मः भवतु, कः क्लेशः अस्ति इति। भोः उक्तं खलु ज्ञाने धर्मः इति चेत् तदा अधर्मोऽपि प्राप्नोति इति पूर्वमेव अस्माभिः शङ्का कृता आसीत् इति चेत् तस्य समाधानम् इतः परं समाधानान्तरमपि यच्छति ग्रन्थकारः। कथम् इति चेत् सत्यं ज्ञाने धर्मः इति चेत् तदा अधर्मः प्राप्नोति इति भवता उक्तं, परन्तु तथा नास्ति। शब्दप्रमाणकाः वयं शब्दप्रमाणकाः वयं नाम शब्दः प्रमाणं येषां ते शब्दप्रमाणकाः वयं वैयाकरणाः शब्दप्रमाणकाः इत्यर्थः। अत्र शब्द इति पदेन श्रुतिः स्वीकर्तव्या। का श्रुतिः अत्र प्रमाणम् इति चेत् एकः शब्दः सम्यक् ज्ञातः सुप्रयुक्तः स्वर्गे लोके कामधुग् भवति इति काचित् श्रुतिः पूर्वमुक्ता, सा इदानीं स्मर्तव्या। शब्दप्रमाणकाः वयं वैयाकरणाः इति। यद् शब्द आह शब्दः यम् अर्थं वदति स एव अस्माकं प्रमाणम्। शब्दः किं वदति? शब्दः शब्दज्ञाने धर्मं वदति, न अपशब्दज्ञाने अधर्मम्। एकः शब्दः सम्यक् ज्ञातः सुप्रयुक्तः स्वर्गे लोके कामधुग् भवति इति श्रुत्या शब्दज्ञाने धर्मं वदति सा श्रुतिः। अपशब्दज्ञाने अधर्मः भवति इति तु न उक्तं तया श्रुत्या। अतः इदानीं शब्दज्ञाने धर्मः तथा अधर्मः, यथा ज्ञाने धर्मः तथा अधर्मः प्राप्नोति इति यदुक्तं तदिदानीं निवारितम्। यच्च पुनः अशिष्ट अप्रतिषिद्धं नैव तद्दोषाय भवति न अभ्युदयाय। इदानीं वेदेन विहितं चेत् तत् कर्तव्यं, तत्करणे धर्मोत्पत्तिः। यदि प्रतिषिद्धं, प्रतिषिद्धस्य करणे अधर्मोत्पत्तिः इति कश्चन नियमः वर्तते। वेदेन न विहितं न च प्रतिषिद्धं तत्करणे धर्मोत्पत्तिरपि न भवति, अधर्मोत्पत्तिरपि न भवति। अतः इदानीम् उदाहरणार्थं हिक्कितं, हसितं, कण्डूयितम् इत्यादिकं तत्र शब्देन न उक्तं न वा प्रतिषिद्धम् इत्यतः तत्करणे अकरणे च धर्मोत्पत्तिर्वा अधर्मोत्पत्तिर्वा किमपि न भवति। सः दोषाय अपि न भवति, न अभ्युदयाय अपि भवति इति कृत्वा ज्ञाने धर्मः तथा अधर्मः इति यः पक्षः पूर्वपक्षिणा उक्तः सः इदानीं परिमार्जितः। उदाहरणात् किं समाधानान्तरमपि पुनः अत्र ग्रन्थकारः दास्यति। अथवा अभ्युपायः एव अपशब्दज्ञानं शब्दज्ञाने इति। शब्दज्ञानार्थम् अपशब्दज्ञानं करणमेव। यो हि अपशब्दान् जानाति शब्दानप्यसौ जानाति। अयम् अपशब्दः इति ज्ञायते चेत् सः शब्दज्ञानम् अवश्यं जानाति इत्येव अर्थः। तर्हि वार्तिकस्य कः अर्थः? ज्ञाने धर्मः इति वदतः भाष्यकारस्य अयमाशयः अपशब्दज्ञानपूर्वके शब्दज्ञाने धर्मः इति। अपशब्दान् जानाति चेत् सः शब्दज्ञानम् अवश्यं जानाति, शब्दं जानाति इत्येव अर्थः। तर्हि अपशब्दज्ञानं करणं भवति शब्दज्ञानस्य। अपशब्दज्ञानपूर्वकं शब्दं जानाति इत्यर्थः। तथा च इदानीम् अपशब्दज्ञानं नान्तरीयकतया तत्र भवति शब्दज्ञाने, परन्तु तस्य पृथक् फलं नास्ति इतिवत्। इति द्वितीयं समाधानं दत्तवान्। तृतीयं समाधानम् अत्र कथयिष्यति। अथवा कूपखानकवदेतद् भविष्यति इति। कूपखानकवदेतद् भविष्यति नाम कूपं यः खनति सः कूपखानकः। कूपखननकाले यदा कूपं खनति तदा तत्र मृदा पांशुभिः सः तस्य शरीरम् अवकीर्णम् आच्छादितं भवति, मलिनं भवति। यदा तु कूपखननं समाप्तं जलस्य उद्भवः सञ्जातः तदानीं तेनैव जलेन तस्य मलिनस्य निवारणं भवति, मलिनं निवारितं भवति। तद्वत् अत्रापि तत्र अपशब्दज्ञाने अधर्मः प्राप्नोतु, क्लेशः नास्ति, परन्तु शब्दज्ञानेन यः धर्मः उत्पद्यते तेन धर्मेण अपशब्दज्ञानेन उत्पन्नस्य धर्मस्य नाशः भवति। यथा कूपखननकाले मृदा पांशुभिः तस्य शरीरम् अवकीर्णं
उत्तरकाले उत्पन्नेन जलेन तस्य शरीरस्य शुद्धीकरणं यथा जातं तद्वत् अत्रापि अपशब्दज्ञाने अधर्मः भवतु कामं तथापि शब्दज्ञानेन उत्पन्नेन धर्मेण तस्य अपशब्दज्ञानेन उत्पन्नस्य धर्मस्य नाशः अवश्यं भवति इति स च भूयसा अभ्युदयेन युज्यते इति ग्रन्थकारः अत्र ब्रूते। इति तर्हि अत्र शब्दज्ञानेपि धर्मः एवं प्रयोगेपि धर्मः इति उक्तं। तदुत्तरम् आचार्यनियमः इत्यत्र कश्चन क्लेशः उक्तः आसीत्। आचार्यनियमः चेत् सर्वलोकः अभ्युदयेन युज्यते प्रयोगे सर्वलोकस्य इत्यादि श्रुत्या तत्र उक्तः आसीत्। आचार्यनियमः इति कश्चन काचित् शङ्का तत्र अवशिष्टा। तस्याः समाधानम् अत्र उच्यते। यदप्युच्यते आचार्ये नियमः इति तत्र याज्ञे कर्मणि सः नियमः अन्यत्र अनियमः इति। तत्र ऋषयः किं कृतवन्तः यर्वाणः तर्वाणः इति नामकाः ऋषयः तत्र वर्तन्ते। ते च तेषां विशेषणानि अपि अत्र उक्तानि। प्रत्यक्षधर्माणः परापरज्ञाः विदितवेदितव्याः अधिगतयाथातथ्याः इत्यादिकमपि उक्तं। ते तत्र भवन्तः यद्वानः तद्वानः इति प्रयोक्तव्ये यर्वाणः तर्वाणः इति प्रयुञ्जते याज्ञे पुनः कर्मणि नापभाषन्ते तैः पुनः असुरैः याज्ञे कर्मणि अपभाषितं ततस्ते पराभूताः इति। यज्ञे यद्वानः तद्वानः इति यत् प्रयोक्तव्यमासीत् तैः तथैव प्रयुक्तं। लोके तावत् यर्वाणः तर्वाणः इति णत्वं कृत्वा तैः प्रयोगः कृतः। पुनः असुरैः किं कृतं यर्वाणस्तर्वाणः इति तत्र प्रयोगः कृतः। इदानीम् अन्यत्र सुष्ठुप्रयोगे धर्मः अपशब्दप्रयोगे अधर्मः इति नास्ति। याज्ञे कर्मणि एव सः नियमः। याज्ञे कर्मणि सः यः शब्दः तत्र प्रयोक्तव्यः तत् त्यक्त्वा अन्यं शब्दं यदि सः प्रयुङ्क्ते तदानीं तस्य अधर्मः भवति। लोके तावत् सः प्रयोगः नास्ति। अतः आचार्यनियमः इत्यत्र याज्ञे कर्मणि सः नियमः अन्यत्र नियमः। लोके तावत् सः किम् अपशब्दप्रयोगस्य अधर्मोत्पत्तिः अपशब्दप्रयोगेण अधर्मोत्पत्तिः भवति इति तु नास्ति। सः प्रयोगः याज्ञे कर्मणि एव अन्यत्र नास्ति इति अत्र एतावता स्थितं। किं पुनः शब्दस्य ज्ञाने धर्मः आहोस्वित् प्रयोगे इति चेत् तत्र ज्ञानेपि धर्मः प्रयोगेपि धर्मः। एवं शास्त्रपूर्वके प्रयोगे अभ्युदयः तत्तुल्यं वेदशब्देन इत्यनेन सर्वत्रापि धर्मः धर्मोत्पत्तिः अस्त्येव इति उक्तम्। इतः परम् उच्यते व्याकरणमित्यस्य शब्दस्य कः अर्थः इति। किमर्थम् अयं प्रश्नः भवति इति चेत् अस्माभिः पस्पशाह्निकस्य आदौ न च अन्तरेण व्याकरणं तस्मादध्येयं व्याकरणं व्याकरणं व्याकरणम् इति बहुधा श्रुतम्। अतः व्याकरणम् इति शब्दस्य कः पदार्थः इति चेत् तत्र उच्यते व्याकरणम् इति शब्दस्य सूत्रं। व्याकरणशब्दस्य सूत्रम् इत्यर्थः। व्याकरणम् ईक्वल् टु सूत्रम् इति उच्यते। तदानीं पुनः शङ्कते पूर्वपक्षी व्याकरणम् इत्यस्य शब्दस्य सूत्रम् इत्यर्थः यदि स्यात् तर्हि षष्ठ्यर्थः नोपपद्यते। वयं तु कथयामः इदं व्याकरणस्य सूत्रमस्ति भोः इदं मीमांसायाः सूत्रमस्ति भोः इति। तर्हि व्याकरणम् ईक्वल् टु सूत्रम् इति यदि उच्यते तर्हि व्याकरणस्य सूत्रमिति प्रयोगः कथं भवितुमर्हति। व्याकरणमेव सूत्रं तद् सूत्रं त्यक्त्वा व्याकरणं नास्ति। अतः किं हि तदन्यत् सूत्रात् व्याकरणं यस्य अतः सूत्रं वर्तते। अतः व्याकरणस्य सूत्रमिति प्रयोगः एव न उपपद्यते। द्वाभ्यामपि शब्दाभ्याम् अष्टाध्यायाः एव प्रतिपादनं क्रियते इति कृत्वा किं व्याकरणस्य सूत्रमिति प्रयोगः न भवितुमर्हति।
षष्ट्यर्थः अनुपपन्नः इति अत्र शङ्का कृता। पुनः आक्षेपान्तरं क्रियते शब्दाप्रतिपत्तिः इति। शब्दानां च अप्रतिपत्तिर्भवति। कथं भवति इति चेत् व्याकरणात् शब्दान् प्रतिपद्यामहे, व्याकरणशास्त्रात् शब्दान् जानीमहे प्रतिपद्यामहे इति उच्यते। न हि सूत्रतः एव शब्दान् प्रतिपद्यन्ते। वयं व्याकरणशास्त्रात् शब्दज्ञानं प्राप्तवन्तः नाम सूत्रात् शब्दज्ञानं प्राप्तवन्तः न। तत्र बहुविधसामग्र्यः सन्ति व्याकरणं नाम, अतः तेभ्यः वयं शब्दज्ञानं प्राप्तवन्तः इत्यर्थः। सूत्रतः एव शब्दज्ञानं प्राप्तवन्तः इति तु नास्ति। तर्हि कस्मात् वयं शब्दज्ञानं प्राप्तवन्तः, शब्दान् जानीमहे इति चेत् व्याख्यानतश्च, व्याख्यानात् शब्दज्ञानं भवति इति उक्तम्। भो तदेव सूत्रं विगृहीतं खलु, यदि पदच्छेदं कुर्मः तदेव विगृहीतं व्याख्यानं भवति। यथा इदानीं वृद्धिरादैच् इति वर्तते, वृद्धिः आत् ऐच् इदमेव व्याख्यानम् इति पदेन कथ्यते खलु इति शङ्कां करोति। तत्र वृद्धिः आदैच् इति एतानि चर्चापदानि इति कथ्यन्ते। इदं व्याख्यानं न भवति। वृद्धिः आदैच् इति इकः गुणः वृद्धिः इति यदुक्तम्, इमानि यानि चर्चापदानि इमानि व्याख्यानम् इत्यनेन न विधीयन्ते। तर्हि किम् इति चेत् उदाहरणं, प्रत्युदाहरणं, वाक्याध्याहारः इत्येतत् समुदितमेव व्याख्यानम् इत्यनेन कथ्यते। तत्र समुदायादेव अर्थनिष्पत्तिः भवति। समुदायात् नाम उदाहरणं वा प्रत्युदाहरणं, तत्र पूर्वतनसूत्रात् अग्रिमसूत्रे अनुवर्तनम्, अपकर्षः इत्येतत् सर्वं यदा अस्माभिः क्रियते तदानीमेव व्याख्यानम् इत्यर्थः लभ्यते। अतः शब्दानाम् अप्रतिपत्तिः भवति इति क्लेशः अत्र स्थितः। एवं तर्हि शब्दः इति उक्तं। व्याकरणम् इत्यस्य शब्दस्य सूत्रम् इत्यर्थः न, व्याकरणम् इत्यस्य शब्दः इत्यर्थः। व्याकरणम् ईक्वल् टु शब्दः। तर्हि अत्र षष्ट्यर्थः उपपद्यते वा इत्यादिकम् अनन्तरं चर्चां कुर्मः। अस्तु, व्याकरणं शब्दः इति चेत् पुनः तत्र आक्षेपं करोति, भोः व्याकरणं शब्दः इति चेत् शब्दे लुडर्थः न उपपद्यते। शब्दे लुडर्थः किमर्थं न उपपद्यते इति चेत् यदि शब्दः व्याकरणं लुट् प्रत्ययः न भवति तत्र। किमर्थं? तत्र करणाधिकरणयोश्च इति सूत्रेण करणे अधिकरणे च अर्थे लुट् प्रत्ययः विधीयते। उदाहरणार्थम् अत्रैव व्याक्रियन्ते शब्दाः अनेन इति व्याकरणम् इति उच्यते। अत्र धातोः लुट् प्रत्यये व्याकरणम् इति शब्दः सिद्ध्यति। परन्तु व्याकरणम् एव शब्दः इति यदि स्वीकुर्मः तदानीं व्याक्रियन्ते शब्दाः अनेन इत्यत्र करणाधिकरणयोश्च इत्यनेन यः लुट् प्रत्ययः विधीयते स्म सः अत्र न विधीयते। व्याक्रियन्ते शब्दाः इत्यत्र शब्दाः कर्मत्वेन अन्वयं प्राप्नुवन्ति, तत्र करणं भवति अन्यत्। इदानीं व्याकरणम् ईक्वल् टु सूत्रं शब्दः इति चेत् तत्र करणाधिकरणयोश्च इत्यनेन विधीयमानः लुट् प्रत्ययः अत्र न भवत्येव इति पुनः शङ्कां करोति इति एका प्रथमा शङ्का। द्वितीयं वर्तते भवे च तद्धितः इति। तत्र भवः इत्यधिकारे तत्र भवः इति सूत्रं वर्तते। तत्र भवः इत्यर्थे केचन प्रत्ययाः विधीयन्ते। भवे अर्थे तद्धित प्रत्ययस्यापि उत्पत्तिः न भवति। कुतः? व्याकरणे भवः योगः वैयाकरणः इति उच्यते। व्याकरणे भवः योगः सूत्रम्, अष्टाध्याय्याः सूत्रम्, इदं वैयाकरणं सूत्रम् इति कथ्यते। इदानीं व्याकरणम् ईक्वल् टु शब्दः इति यदि स्वीकुर्मः तर्हि शब्दे न कोऽपि योगः भवति। तर्हि वैयाकरणः इति प्रयोगः तत्र न सङ्गच्छेत इति द्वितीयः दोषः, भवे च तद्धितः इति। तृतीयं वदति पुनः प्रोक्तादयश्च तद्धिताः इति। प्रोक्तादयश्च तद्धिताः इति तृतीयं। तेन प्रोक्तम् इति किञ्चित् सूत्रं वर्तते। पाणिनिना प्रोक्तं पाणिनीयं,
एवम् आपिशलिना प्रोक्तम् आपिशलम्, एवं काशकृत्स्नेन प्रोक्तं काशकृत्स्नं सूत्रं वार्तिकम् इत्यादिकं काशकृत्स्नेन इदं सूत्रं प्रोक्तं काशकृत्स्नं सूत्रम्, एवम् आपिशलिना प्रोक्तम् आपिशलं सूत्रम् इत्यादिकम् उच्यते। तत्र पाणिनिना शब्दाः न प्रोक्ताः, अतः इदानीं किं तेन प्रोक्तम् इत्यर्थे ये प्रत्ययाः भवन्ति स्म प्राप्यन्ते स्म ते अत्र न प्राप्यन्ते। इदानीं पाणिनिना तु सूत्राणि प्रोक्तानि न तु शब्दाः, तर्हि पाणिनिना प्रोक्ताः शब्दाः इत्यर्थे सः प्रत्ययः एव न स्यात् इत्येकम्। ततः उच्यते किमर्थम् इदम् उभयम् उच्यते, भवे च तद्धितः प्रोक्तादयश्च तद्धितः इति किमर्थं द्वयम् उच्यते? प्रोक्तादयश्च तद्धिताः इति केवलम् उच्यताम्। प्रोक्तादयश्च तद्धिताः इत्यत्र आदिपदेन भवे च तद्धितः इत्यपि गृह्यते। आदिपदेन तस्यापि ग्रहणं यदि भवति, पुनः भवे च तद्धितः इति वार्तिकान्तरस्य आरम्भे किम्? अतः तत्र समाधानं यच्छति, पुरस्तादिदम् आचार्येण दृष्टं भवे च तद्धितः इति तत् पठितम्। आदौ भवे च तद्धितः इति वार्तिकं दृष्टम्, अतः तत् पठितम्। एवं तत उत्तरकाले प्रोक्तादयश्च तद्धिताः इति पुनः वार्तिकान्तरं दृष्टं, तदपि पठितम्। इदानीं प्रोक्तादयश्च तद्धिताः इति पठितमिति कृत्वा भवे च तद्धितः इति वार्तिकं न निवारयति आचार्याः, कृत्वा न निवर्तयन्ति आचार्याः। तत्र पाणिनिरपि वार्तिकाचार्यः अपि सूत्राणि कृतानि चेत् तस्य किं निवर्तनं न कुर्वन्ति, निवृत्तिः तेषां न भवति इति अस्य आशयः। तर्हि अत्र दोषः स्थितः। शब्दः व्याकरणम् इति चेत् शब्दे लुडर्थः नोपपद्यते, भवे च तद्धितः नोपपद्यते, प्रोक्तादयश्च तद्धिताः नोपपद्यन्ते इति अत्र स्थितम्। अत्र एकस्य दोषस्य निवारणं करोति आचार्यः। अयं तावद् अदोषः, प्रथमः दोषः यः उक्तः भवे च तद्धितः इति यः दोषः उक्तः तस्य वारणं करोति। कथं? शब्दे लुडर्थः इति यः दोषः शङ्कितः सः दोषः न। कथम् इति चेत् करणाधिकरणयोश्च इति सूत्रेणैव ल्युट् प्रत्ययः अत्र न विधीयते। अपि च अन्यदपि कारके विधानार्थं सूत्रं वर्तते कृत्यल्लुटो बहुलम् इति। अन्येष्वपि कारकेषु कृत्यल्लुटो बहुलम् इति सूत्रेण अत्र ल्युट् प्रत्ययः विधातुं शक्यते इति। यथा इदानीं प्रस्कन्दनं प्रपतनम् इति वर्तते। प्रपतति वृक्षात् इत्यत्र इत्यर्थे प्रत्युपसर्गपूर्वकात् पत् धातोः ल्युट् प्रत्ययः क्रियते चेत् प्रपतनम् इति भवति। एवमत्रापि व्याकरणम् इत्यपि अन्येष्वपि कारकेषु ल्युट् प्रत्ययविधानं कर्तुं शक्यते इति प्रथमः यः दोषः उक्तः सः इदानीं निवारितः। द्वितीयः, तत्र उक्तं खलु शब्दैरपि शब्दाः व्याक्रियन्ते, व्याकरणम् इत्यस्य शब्दः इत्यर्थः उक्तः, तर्हि शब्दैरपि शब्दाः व्याकर्तुं व्याक्रियन्ते इति उक्तं। कथं? गौः इत्युक्ते सर्वे सन्देहाः निवर्तन्ते। कथम्? अयम् अश्वो न, अयं गर्दभः न इति गौः इति शब्दे ज्ञाते अन्ये सर्वे सन्देहाः स्वयं निवर्तन्ते एव। तत्र शास्त्रादिमती यदा कञ्चित् प्रति वयम् अयं गौः इति वदामः तदा तत्र वाचकान्तराणाम् अन्येषां शब्दानां निवृत्तिः स्वयं भवति। एकस्मिन् उदाहरणे उपन्यस्ते अन्येषाम् उदाहरणं तत्सदृशानां वा शब्दान्तराणां वा अवश्यं निवृत्तिः तत्र भवत्येव। अतः शब्दैरपि शब्दाः व्याक्रियन्ते इति अत्र स्थितं। तर्हि द्वितीयः तृतीयश्च दोषः स्थितः। अयं तर्हि दोषः कः? भवे च तद्धितः प्रोक्तादयश्च तद्धिताः इति ये दोषाः उत्पन्नाः ते इदानीमपि तथैव सन्ति। तर्हि तेषां निवारणं कथम् इति चेत् एवं तर्हि लक्ष्यलक्षणे व्याकरणम् इति अत्र आरब्धम्। लक्ष्यञ्च लक्षणञ्च लक्ष्यलक्षणे, लक्ष्यलक्षणे व्याकरणं भवति इत्यर्थः। लक्ष्यं नाम किं, लक्षणं नाम किम् इति प्रश्नः। लक्ष्यं नाम शब्दः, लक्षणं सूत्रम्, एतद्द्वय समुदितमेव व्याकरणं भवति इत्यर्थः। लक्ष्यलक्षणे व्याकरणं
शब्दः सूत्रम् एतद्वयं समुदितं सत् व्याकरणम् इति कथ्यते। तदुत्तरं शङ्कते समुदाये व्याकरणशब्दः प्रवृत्तः चेत् तत्र अवयवे नोपपद्यते। किमर्थं नोपपद्यते इति तत्र अहम् इदानीं वृद्धिरादैच् इति सूत्रस्य अध्ययनं करोमि चेत् तद्विषयक वैयाकरणः अहं भवामि। सूत्रस्य केवलस्य अध्ययनं करोमि चेत् वैयाकरणः इति नाम भवति। इदानीं तत्र शब्दस्य ज्ञानं नास्ति मम, तथापि कथं तर्हि वैयाकरणः इति प्रयोगः? सूत्राणि च अपि अधीयानः इष्यते वैयाकरणः इति। शब्दादिकं तु मया न ज्ञाते। वृद्धिरादैच् इति सूत्रस्य तदर्थस्य च ज्ञानमस्ति। तद्विषयकवैयाकरणवान् वैयाकरणः अहम् इति वदामि। तर्हि तत्र समुदाये प्रवृत्तः शब्दः अवयवे न उपपद्येत इति चेत् तत्रापि उच्यते अयं दोषः एव न। किमर्थम् इति चेत् समुदायेषु हि शब्दाः प्रवृत्ताः अवयवेष्वपि प्रवर्तन्ते। यथा तत्र पूर्वे पाञ्चालाः, उत्तरे पाञ्चालाः, तैलं भुक्तं, घृतं भुक्तं, शुक्लो नीलः, कृष्णः इत्यादिकानि उदाहरणानि अत्र भाष्यकारैः दर्शितानि। पूर्वे पाञ्चालाः, उत्तरे पाञ्चालाः नाम तत्र पाञ्चालाः इति एकः महान् देशः वर्तते। तत्र पूर्वदेशीयाः, उत्तरदेशीयाः एवं पश्चिमदेशीयाः इति विभागः क्रियते। अत्र समुदायेषु हि शब्दाः प्रवृत्ताः। पाञ्चाल इति शब्दः समानः, तत्र पूर्वः, पश्चिमः, उत्तरम् इत्यादिकं विभागम् अनन्तरं कृतवन्तः। तर्हि समुदाये शब्दाः अवश्यं प्रवृत्ताः एव, तथापि अवयवेषु अपि वर्तन्ते एव खलु। यथा इदानीं तैलं भुक्तम् इति वर्तते। एकस्मिन् भाण्डे, पात्रे सम्पूर्णं किं तैलं वर्तते। तदेकदेशः अस्माभिः भुज्यते। तैलं भुक्तं नाम सम्पूर्णं तैलं भुक्तम् इति न, घृतं भुक्तं नाम समग्रं घृतं भुक्तम् इति न। तदेकदेशः तैलं वा घृतं वा भुज्यते। तर्हि कः प्रयोगः क्रियते अस्माभिः? तैलस्य एकदेशः भुज्यते भुक्तम् इति तु न प्रयोगः क्रियते। तैलं भुक्तम् एवं घृतं भुक्तं सम्पूर्णं भुक्तं वा न, तदेकदेशेपि समुदायेषु शब्दाः प्रवृत्ताः एकदेशे अपि वर्तन्ते इति ज्ञायते खलु। अतः अयं दोषः न। समुदाये प्रवृत्ताः शब्दाः अवयवेषु न भवन्ति इति यः दोषः आक्षिप्तः सः नास्ति इति उक्तम्। एवं शुक्लो नीलः, कृष्णः। शुक्लो नीलः नाम एकं पटं स्वीकुर्मः चेत् तत्र शुक्लवर्णः सम्पूर्णभागे अस्ति इति न। एकदेशे शुक्लः वर्णः वर्तते, एकदेशे कृष्णः वर्णः वर्तते इत्यर्थः। तत्रापि तर्हि पटः अयम् एकत्र कृष्णः वर्तते, अपरत्र शुक्लः वर्तते। तर्हि अयं कृष्णः पटः, कृष्णः शुक्लः पटः इति कथं व्यवहारः इति चेत् एवमेव समुदाये प्रवृत्ताः शब्दाः अवयवेपि भवन्ति इति। तत्र शुक्लस्य आधिक्यात् शुक्लः पटः, कृष्णस्य आधिक्यात् कृष्णः पटः इति उच्यते। अथवा इति लक्ष्यलक्षणे व्याकरणं लक्ष्यं लक्षणम् एतत् समुदितमेव व्याकरणं भवति इति अत्र उक्तम्। पूर्वतन दोषोद्धारणम् अत्र इदानीं करोति। अथवा पुनरस्तु सूत्रं व्याकरणमित्यनेन सूत्रमेव भवतु, कः क्लेशः इति चेत् पुनः भो तत्र उक्तं सूत्रे व्याकरणे षष्ठ्यर्थः नोपपद्यते इति चेत् तत्र पुनः उच्यते अयं दोषः न। व्यपदेशवद्भावेन वयम् अस्य निवारणं कुर्मः। व्यपदेशवद्भावः नाम व्यपदेशवदे एकस्मिन् असहाये व्यपदेशवद्भावः क्रियते। तत्र लौकिकम् उदाहरणमपि दर्शयति। राहोः शिरः इति। राहुरेव शिरः खलु, पुनः राहोः शिरः इति कथम् अवयवावयवीभावसम्बन्धः वक्तुं शक्यते? राहुरेव यदि शिरः तर्हि अयं शिरः राहोः इति कथं वा युज्यते इति प्रश्ने तत्र उच्यते व्यपदेशोद्भावः। तत्र अनेकावस्थायुक्तं शिरः राहुः इत्युच्यते। यत्किञ्चित् एकावस्थायुक्तं शिरः एकावस्थायुक्तं शिरः इति पदेन कथ्यते। तर्हि राहोः शिरः इति यथा प्रयोगः उपपद्यते अत्रापि व्याकरणस्य सूत्रम् इत्यर्थोऽपि उपपद्यते एव। व्याकरणम् इत्यनेन अत्र इदानीम् अष्टाध्यायी स्वीक्रियते। अष्टाध्याय्याः सूत्रं तदेकदेशः। सूत्रं नाम अष्टाध्याय्येकदेशः सूत्रं भवति।
तर्हि व्याकरणस्य सूत्रं नाम व्याकरणं नाम इदानीम् अष्टाध्यायी अनेकावस्थायुक्तम् एका अवस्थायुक्तम् एकं सूत्रं नाम अवयवी भवति अष्टाध्यायी, अवयवः भवति सूत्रम्। तर्हि यथा राहोश्वरः इत्यत्र सम्बन्धः कल्पितः तद्वत् व्याकरणस्य सूत्रम् इत्यत्रापि षष्ट्यर्थः उपपद्यते इति अत्र उच्यते। अतः अयं दोषः न इति अत्र परिगण्यते। इति लक्षलक्षणे व्याकरणम् इति अत्र समाप्तः। एतद्विषये यदि प्रश्नाः सन्ति प्रष्टुमर्हन्ति। अग्रे अन्ये केचन विचाराः आरभ्यन्ते। नमस्ते आचार्य। वै अर्थैः इत्युक्ते किम् अत्र? आमां भगिनि, वै अर्थैः इति प्रयुक्तं भवता? किं किं किं? वै अर्थैः इति एकं पदं प्रयुक्तं। वैयर्थ्यम् इत्युक्ते किम्? व्यर्थस्य भावः वैयर्थ्यं, व्यर्थता इत्यर्थः, व्यर्थं भवति। अस्तु व्यर्थम् इति। अस्तु, धन्यवादः। अस्तु, तर्हि यदि प्रश्नाः सन्ति कक्षायाः अन्ते प्रष्टुं शक्यन्ते। इदानीम् अग्रे गच्छामः। लोके केचन शब्दाः अस्माभिः उदाहरणं सम्यक् सम्यक् अस्ति, शब्दः सम्यक्। लोके केचन शब्दाः अस्माभिः प्रतिनित्यं प्रयुज्यन्ते। तेषां साधुता एवम् असाधुता कथमिति इदानीं केचन शब्दाः मया चिताः, तान् इदानीं पश्यन्तः गच्छामः। प्रार्थयित्वा इति अस्माभिः कदाचित् प्रयोगः क्रियते। तं देवं प्रार्थयित्वा इत्यादिकं प्रयोगे वयं पश्यामः इत्यादि शब्दं। तत्र वस्तुतः किं स्यात् इति चेत् प्रार्थ्य इति रूपं स्यात्, रूपं भवेत्। कथम् इति चेत् तत्र प्र इत्युपसर्गपूर्वकात् अर्थधातोः त्वा प्रत्ययः, त्वा प्रत्ययः यदा क्रियते प्र अर्थ इत्यनयोः समासः भवति। कुगतिप्रादयः इत्यनेन प्रातिसमासे, ततः समासेन पूर्वे क्त्वोल्यपु इति सूत्रेण ल्यपादेशे त्वा इत्यस्य लप् इत्यादेशे प्रार्थ्य इति रूपं भवति। प्रार्थयित्वा इति रूपम् असाधु असाधु एव भवति। प्रार्थयित्वा इति रूपं न प्रयोक्तव्यं, प्रार्थ्य इत्येव रूपं प्रयोक्तव्यम्। अतः सभायां विद्यमानान् प्रार्थ्य भाषणारम्भं करोमि इति प्रार्थ्य इत्येव रूपं साधु। ततः वावन्द्य इत्यपि प्रयोगः लोके श्रूयते। तत्र वदि अभिवादनस्तुत्योः इति धातुः वर्तते। तस्य यङ् प्रत्ययं कृत्वा तस्य लुकञ्च कृत्वा द्वित्वादिकार्यं तु यथा पूर्वं यङि भवन्त्येव, तत्र त्वा प्रत्ययः तस्य इडागमः। तदानीं वावन्दित्वा इति रूपं। वन्द् वावन्द् तत्र दीर्घः भवति। दीर्घोकितः इति सूत्रेण दीर्घे वावन्द् इडागमः त्वा प्रत्ययः वावन्दित्वा इति रूपं भवति। इदमेव रूपं साधु भवति। वावन्द्या इति कश्चित् प्रयुज्यते, तद् असाधु भवति। वावन्द्या इति लप्रत्ययः कदा भवति? समासः यदि भवति तदानीमेव लप्रत्ययः। समास उपसर्गसहितं सहितः सः धातुः यदा भवति तदानीमेव वावन्द्य, इदानीम् आगत्य, समर्प्य इत्यादि उदाहरणानि यथा सन्ति तद्वत् वावन्द्य इति रूपं न भवति। अत्र वावन्द्य इत्यत्र उपसर्गः एव नास्ति, समासः न जातः एव।
अतः तत्र लप्रत्ययस्य प्रसक्तिरेव नास्ति। वावन्दे इति रूपम् असाधु। एवं वावन्दित्वा इत्येव प्रयोक्तव्यं। सभायां विद्यमानान् वावन्दित्वा भाषणारम्भं करोमि इत्येव प्रयोक्तव्यम्। एवम् अग्रिमः शब्दः वर्तते अन्विष्यति। अन्विषति अन्विषति इति बहुधा प्रयोगः श्रूयते अस्माभिः। तत्र अनु इति उपसर्गपूर्वकात् इषु गतौ इषगतौ इति दिवादिगणीयः कश्चित् धातुः वर्तते। तस्य दिवादिगणे पठितः इति कृत्वा दिवादिभ्यः शन् इत्यनेन शन् विकरणः। अतः अनु इष्यति इको यणचि इत्यनेन यणादेशे अन्विष्यति इति रूपं भवति। कदाचित् अन्विषति अनु इषति अन्विषति इति रूपं न भवति कदापि। इषति इति रूपं कस्यापि धातोः नास्ति। एकं तु क्र्यादिगणे कश्चन धातुः पठितः तस्य इष्णाति इति रूपं भवति। भादिगणे यः धातुः पठितः इष इच्छायाम् इति धातुः तस्य इच्छति इति रूपम् इच्छादेशः भवति। इच्छति इति रूपं भवति। दिवादिगणे पठितस्य धातोः इष्यति अनु इष्यति अन्विष्यति इति रूपमेव साधु। इषति इति कस्यापि धातोः रूपं नास्ति। अतः तत्र नरत्नमन्विष्यति मृग्यते हि तत् इति कुमारसम्भवस्य उदाहरणमपि यत्र दत्तं वर्तते। इति अन्विषति इति रूपम् असाधु एव। अन्विष्यति इत्येव साधु। अन्यदेकम् अत्र बहवः स्त्रियः सन्ति। ह्यः अपि पाठनकाले अयं प्रयोगः कृतः बहुषु भाषासु इति। बह्वीषु भाषासु बहुषु भाषासु इति किम् अनयोः सम्यक् इति चेत् द्वयमपि सम्यक् एव। किमर्थम् इति चेत् तत्र स्त्रीप्रत्ययप्रकरणे बह्वादिभ्यश्च इति एकं सूत्रं वर्तते। तेन सूत्रेण ङीष् प्रत्ययः विकल्पेन विधीयते। बहु इत्यस्मात् ङीष् प्रत्ययः क्रियते चेत् बह्वी इति रूपम्। बहु इत्यस्मात् ङीष् प्रत्ययः न क्रियते चेत् बहुः इत्येव रूपम्। अतः एकवचने बहुः इति रूपं बह्वी इति च रूपं भवति। एवं बहुवचने तावत् बहवः स्त्रियः एवं बह्व्यः स्त्रियः इति द्वयमपि रूपं साधु एव। बह्वादिभ्यश्च इति सूत्रं तेन सूत्रेण विकल्पेन ङीष् प्रत्ययः भवति इति अत्र स्मर्तव्यम्। तदुत्तरं जागृ धातुः वर्तते। जागृ निद्राक्षये इति धातुः सः। जागृ धातोः तप्रत्ययं यदा कुर्मः तदानीं तत्र जाग्रो विचिन्नल् ङित्सु इति सूत्रेण गुणः भवति। जागृ त इत्यवस्थायाम् इडागमः अपि भवति। जागृ इ त ततः जाग्रो विचिन्नल् ङित्सु इत्यनेन जागृ धातोः गुणः भवति। तर्हि जागर इ त ततः योजनेन जागरितः इति रूपं भवति। सः जागरितः अस्ति भोः इत्येव प्रयोगः। जागृतः जागृतः इति यः प्रयोगः श्रूयते सः अशुद्धः एव। अतः सः कक्षायां जागरितः वर्तते इति प्रयोगः एव साधु। जागृतः इत्यस्य प्रयोगस्य साधुता नास्ति। एवं जागृतिः इत्यपि अस्माभिः प्रयुज्यते कदाचित्। जागर्या जागरा इति प्रयोक्तव्ये जागृतिः इति शब्दस्य प्रयोगः श्रूयते। तत्र जागृधातोः तिन् प्रत्यये प्राप्ते स्त्रियां तिन् इत्यनेन जागृधातोः तिन् प्रत्ययः उच्यते। ततः जागर्ते रकारो वा इत्यनेन अकारप्रत्ययः भवति। एवं शप् प्रत्ययोपि भवति। जागृधातोः अ प्रत्ययः एवं शप् प्रत्ययः। ततः सार्वधातुके यक् इत्यनेन यक् इत्यागमे जागर्या जाग्रो विचिन्नल् ङित्सु इति सूत्रेण गुणे जागरु यु आ जागर्या स्त्रियां जागर्या इति शप् प्रत्यये जागरा इति अप्रत्यये च रूपं सिद्ध्यति। जागृतिः इति यः शब्दः श्रूयते सः अपशब्दः एव। तत्र जागृधातोः स्त्रियां तिन् इत्यनेन तिन् प्रत्ययः न भवति। तिन् प्रत्यये प्राप्ते एव जागर्ते रकारो वा इत्यनेन तिन् प्रत्ययस्य
स्थाने श इति प्रत्ययः एवम् अकारः अकारप्रत्ययोपि भवति। अतः जागर्या जागरा इति रूपद्वयं साधु। जागृतिः इति यः शब्दः सः अशुद्धः एव। अतः वृष्टिकाले चलनवेलायां जागर्या कर्तव्या, जागर्या अथवा जागरा कर्तव्या इति अत्र प्रयोक्तव्यम्। अन्यदेकम् अत्र संशयः भवति बहूनाम्, उषित्वा वस्तुम् इति। तत्र वसु धातोः त्वा प्रत्ययः क्रियते। त्वा प्रत्ययः कित् इति कृत्वा किति परे सम्प्रसारणं भवति वचस्वपि अजादीनां किति इत्यादि सूत्रेण। तत्र अयं वसु धातोः त्वप्रत्ययं यदा कुर्मः, त्वा इति प्रत्ययः कित् इति कृत्वा कित् प्रत्ययकरे परे सम्प्रसारणं भवति। सम्प्रसारणं नाम इज्ञणः सम्प्रसारणं। यणः स्थाने ये इकः तेषां सम्प्रसारणम् इति संज्ञा भवति। अतः वा इत्यस्य उकारः भवति सम्प्रसारणाच्यत्यनेन पूर्वरूपे, उस् वस् इत्यस्य उस् इति रूपं भवति। तदुत्तरम् इडागमे षत्वे उषित्वा इति रूपं भवति। उषितुम् एवं तत्र उषितुम् इत्यादिकं रूपं नास्ति। उषित्वा इति त्वाप्रत्यये परे कित्वं तत्र अस्ति इति कृत्वा सम्प्रसारणं भवति। अतः उषित्वा इति रूपम्। एवं वस्तुं वसितुम् इत्यादिकं नास्ति, वस्तुम् इत्येव रूपम्। अतः वस् धातोः तत्र तुमुन् प्रत्ययः, अयं तुमुन् प्रत्ययः कित् न इति कृत्वा सम्प्रसारणादिकं न भवति। वस् तुमुन् योजनेन वस्तुम् इत्येव रूपं। वसितुं तत्र किम् उषितुम् इत्यादिका इत्येते प्रयोगाः असाधवः एव भवन्ति। वस्तुम् इत्यादि वस्तुम् इत्येव साधु, उषितुम् इत्येव साधु। उषित्वा वस्तुम् इति। यशोधा गां बन्धुं गच्छति इति कश्चन बध धातोः विषये, अत्र बन्धधातोः विषये चर्चा। तत्र बद्धः बद्धवान् बद्ध्वा बन्धुं बन्धितव्यं बध्नन् इति। अत्र कदाचित् वयं बद्धुम् इत्यपि प्रयोगं कुर्मः, एवं बन्धवान् इत्यपि प्रयोगं कुर्मः, बन्ध्वा इत्यपि प्रयोगं कुर्मः। परन्तु किं तत्र कः सम्यक् प्रयोगः इति अत्र ज्ञातव्यः। बद्धः इति यदा तप्रत्ययः क्रियते, बन्ध धातोः तप्रत्ययः यदा क्रियते, तप्रत्ययः कित् इति कृत्वा अनिदितां हल उपधायाः निति इति सूत्रेण नकारस्य लोपः भवति। अतः बद्धः इति रूपं साधु इष्यते। एवं बद्धवान् इत्यत्रापि बन्धधातोः तवतु प्रत्ययः कित् इति कृत्वा तत्रापि इदानीम् अनिदितां हल उपधायाः निति इति सूत्रेण नकारस्य, बन्ध इत्यत्र यः नकारः तस्य नकारस्य लोपे बद्धवान् इति रूपं भवति। बद्ध्वा इत्यत्रापि समानं। बन्धधातोः त्वा प्रत्ययः तत्र अनिदिताम् इत्यादिना सूत्रेण न लोपे बद्ध्वा इति रूपं भवति। बन्ध्वा बन्धवान् बन्धुं किं बन्धः इत्यादीनि रूपाणि न सन्ति। एवं बन्धुम् इति वर्तते। बन्धुम् इत्यत्र तुमन् प्रत्ययः, अयं तुमन् प्रत्ययः कित् न इत्यतः न लोपः न भवति। अनिदितां हलोपधायाः निति सूत्रेण किति ङिति प्रत्यये परे केवलं न लोपः विधीयते। तुमन् प्रत्ययः न गित् न वा ङित् इति कृत्वा तस्मिन् प्रत्यये परे न लोपः न भवति। अतः बन्धुम् इत्येव रूपम् अत्र इष्यते। एवं बन्धितव्यं तव्यत् प्रत्ययः, अत्र तव्यत् प्रत्ययोपि न कित् न वा ङित् इति कृत्वा तत्र नलोपस्य प्रसक्तिः नास्ति। अतः बन्धितव्यम् इति रूपं भवति। बध्नन् इति कश्चन अपरः प्रयोगः। बध्नन् इत्यत्र नलोपः भवति। तत्र बन्धधातोः शत्रुप्रत्ययं यदा कुर्मः, शत्रुप्रत्ययः सार्वधातुकः अपित् इति कृत्वा अपित् सार्वधातुकं ङिद्वत् स्यात् इत्यनेन तस्य ङित्वं विधीयते। ङित्वे सति न लोपः भवति। इदानीं कित्वं ङित्वं तत्र अस्ति इति कृत्वा सार्वधातुकम् अपित् इति सूत्रेण ङित्वे सति अनिदिताम् अलौपधायाः निति सूत्रेण न लोपे बध्नन् इति रूपम् अत्र भवति।
अतः बद्धः, बद्धवान्, बद्ध्वा, बन्धुं, बन्धितव्यं, बध्नन् इति इत्येतानि रूपाणि साधु रूपाणि भवन्ति। ततः अग्रिमः शब्दः वर्तते तर्जति तर्जयते इति। तर्जयति इति रूपं रूपस्य प्रयोगं वयं बहुधा कुर्मः, परन्तु सः साधुशब्दः न। किमर्थम् इति चेत् तत्र तर्जधातोः भ्वादि तर्ज इति धातुः, तर्जभर्त्सने इति धातुः वर्तते। सः भ्वादिगणे पठितः। तदानीं शपि तिपि तर्जति इति रूपं भवति। चुरादिगणेपि एकः धातुः पठितः। तत्र चुरादिगणे पठितस्य तर्जधातोः निचश्च इति सूत्रेण उभयपदित्वं प्राप्तम्। अर्थात् आत्मनेपदित्वमपि प्राप्तं, परस्मैपदित्वमपि अत्र प्राप्तं। तर्जयते इत्येव प्रयोगः कथम् इति चेत् तत्र आकुस्मादात्मनेपदिनः इति एकं गणसूत्रं वर्तते। तद्गणे आकुस्मादिगणे अस्य तर्जधातोः पाठात् आत्मनेपदमेव भवति, न तु तर्जयति इति। आत्मनेपदमेव, न तु परस्मैपदम्। अतः तर्जति इति भ्वादिगणीय धातोः प्रयोगे तर्जयते इति चुरादौ विद्यमानस्य तर्जधातोः प्रयोगः। तर्जयते तर्जति, तर्जयति इति यः प्रयोगः सः असाधुः एव। अतः आचार्यः तर्जयते अथवा तर्जति इति प्रयोगः युज्यते। अग्रिमः शब्दः वर्तते प्रार्थये इति। अत्र अर्थधातुः वर्तते। अयम् अर्थधातुः चुरादौ पठितः। चुरादिगणे अस्य धातोः पाठः कृतः वर्तते। अत्रापि आगर्वादात्मनेपदिनः इत्यनेन आत्मनेपदमेव विधीयते। प्रार्थयामि इति लोके यः अशुद्धः प्रयोगः, तस्य प्रयोगः न कर्तव्यः अस्माभिः। अतः इदानीम् आगर्वादात्मनेपदिनः इत्यनेन तस्य आगर्वादिगणे अस्य पाठात् आत्मनेपदमेव अत्र विधीयते। अतः अहं प्रार्थयन् अस्मि इति प्रयोगः न कर्तव्यः। प्रार्थयन्, प्रार्थयामि इत्येते प्रयोगाः अशुद्धाः एव। अतः यदि आत्मनेपदं भवति तर्हि तत्र लटश्चतुर्शानचावप्रथमा समानाधिकरणे इति सूत्रेण शानच् प्रत्ययः भवति आत्मनेपदं चेत्। अतः प्रार्थयमानः इति तत्र रूपं साधुतां भजते, न तु तत्र प्रार्थयामि अथवा प्रार्थयन् इत्येते अपशब्दाः एव भवन्ति। प्रार्थयमानः इत्येव। अतः अहं प्रार्थये, आचार्यान् अहं प्रार्थये इत्येव प्रयोगः सम्यक्। एवम् अन्योपि शब्दः वर्तते प्रज्वालयति प्रज्वलयति इति। प्रज्वालयति इति शब्दः अपशब्दः, प्रज्वलयति इति शब्दः साधुशब्दः भवति। कथं तस्य साधुता इति चेत् तत्र उपसर्गसहितस्य ज्वलधातोः मित्वं विधीयते। तत्र घटादयः मितः इति किञ्चित् गणसूत्रं वर्तते। तद्गणे ज्वलधातोः पाठात् अस्य मित्वं विधीयते। अतः इदानीं मितां ह्रस्वः इति एकं सूत्रं वर्तते। येषां येषां मित्वं वर्तते तेषां सर्वेषामपि ह्रस्वः मितां ह्रस्वः इति सूत्रेण विधीयते। अतः तदानीं ह्रस्वः भवति चेत् प्रज्वलयति इति रूपम्। अयमपि चुरादिगणे एव पठितः। ज्वालयति इति रूपं न, ज्वलयति इति रूपं। ज्वलि इति रूपं भवति, तदुत्तरं ज्वलयति। सोपसर्गस्य ज्वलधातोः मित्वं ततः ह्रस्वः, प्रज्वलयति इत्येव रूपम्। यदा ज्वलधातुः निरुपसर्गः पठ्यते, उपसर्गरहितः सन् पठ्यते, तदानीं तत्र अनुपसर्गाद्वा इत्यनेन ह्रस्वस्य विकल्पः उच्यते। उपसर्गरहितात् ज्वलः क्मल क्वल इत्येतेषां धातूनां ह्रस्वः विकल्पेन विधीयते अनुपसर्गाद्वा इति सूत्रेण। अतः तत्र इदानीं किं ज्वालयति इति ह्रस्वाभावे ज्वलयति इति ह्रस्वस्य पक्षे। यदा तु उपसर्गसहितः अयं धातुः पठ्यते तदानीं प्रज्वलयामि प्रज्वलयति इत्येव रूपम्। यदा निरुपसर्गः पठ्यते तदानीं ह्रस्वविकल्पः वक्तुं शक्यते। ज्वालयति ज्वलयति इति रूपाणि सिद्ध्यन्ति।
प्रज्वालयति इति उपसर्गसहितात् ज्वलधातोः तत्र उपसर्गसहितस्य ज्वलधातोः यदि दीर्घं कुर्मः अयं सम्यक् न। प्रज्वालयति इति असाधुः शब्दः एव। एवम् अन्योपि तस्यैव धातोः प्रयोगः श्रूयते, प्रज्वलय्य इति। तत्र उपसर्गसहितस्य धातोः मित्वं तु विहितं, घटादयो मितः इति गणसूत्रेण। अतः अत्र मितां ह्रस्वः इति सूत्रेण ह्रस्वोऽपि विधीयते। प्रज्वल अयं चुरादिगणीयः इति कृत्वा णिच् भवत्येव, अतः प्रज्वल इ इति निचन्तः अयं धातुः, तस्मात् त्वा प्रत्ययः क्रियते। त्वा प्रत्ययस्य लबादेशः अपि क्रियते। प्रज्वल इ त्वा इत्यस्य लबादेशे यकारः शिष्यते। प्रज्वल इ य इत्यवस्थायां लेपि लघुपूर्वात् इति सूत्रेण लेपि परे लघुपूर्वात् धातोः णिचः अयादेशः विधीयते। अयादेशे प्रज्वलय्य इति रूपं। प्रज्वाल्य इति यः शब्दः सः युक्तः न, सः अपशब्दः एव। अतः प्रज्वलय्य, दीपं प्रज्वलय्य कार्यक्रमस्य आरम्भं कुर्मः इति प्रयोगः साधु। प्रज्वाल्य प्रज्वालयित्वा इत्यादिकं न वक्तव्यम् इति अत्र आशयः। एवम् अतिक्रामति इति कश्चन शब्दः वर्तते। तत्र लोके अस्माभिः अयं तम् अतिक्रमति, रामः रावणम् अतिक्रमति इत्यादीन् प्रयोगान् श्रुतवन्तः। तत्र कथं साधुता तस्य इति चेत् अतिक्रमति इति शब्दः असाधुरेव। तत्र क्रमः पादविक्षेपे इति धातोः, क्रमधातोः तत्र वाभ्याशभ्याशभ्रमुक्रमुक्लमुत्रसि त्रुटि लशः इति सूत्रेण षन् प्रत्ययः विकल्पेन विधीयते। षन् प्रत्ययः विकल्पेन विधीयते चेत् क्रम याति अपरस्मिन् पक्षे शप्रत्ययोपि भवति उत्सर्गतः। अतः इदानीं किं क्रम आति क्रम याति, अस्याम् अवस्थायां क्रमः परस्मैपदेषु इति सूत्रेण दीर्घः अपि विधीयते। तदानीं षन् प्रत्ययः यदा क्रियते क्राम्यति इति रूपम्, एवं शप्रत्ययः यदा क्रियते तदानीं क्रामति इति रूपं, दीर्घः उभयत्रापि भवति। क्रमः परस्मैपदेषु इति सूत्रेण क्रामति क्राम्यते इति। क्रमते इत्यपि कश्चन प्रयोगः वर्तते। तत्र अनुपसर्गाद्वा इति सूत्रेण क्रमधातोः आत्मनेपदं भवति। अतः क्रमते इति रूपम्। अतः क्राम्यति क्रामति क्रमते इति रूपत्रयं साधु भवति। अतिक्रमति इति यः प्रयोगः सः असाधुरेव। उपसर्गसहितः भवति चेत् क्रमधातुः तत्र परस्मैपदं न भवति। निरुपसर्गादेव क्रमधातोः आत्मनेपदं तत्र विहितम्। अतिक्रमति इति रूपम् असाधु एव। अतः क्राम्यति क्रामति क्रमते इत्येव रूपं साधु भवति। ततः वर्तते देवालयः इत्यत्र सन्धिः कथं प्रसिद्धम् इदम् उदाहरणं। देवालयः इत्यत्र कथं सन्धिः इति चेत् तत्र अस्माभिः श्रूयते सवर्णदीर्घः, अकस्सवर्णे दीर्घः इत्यनेन सवर्णदीर्घसन्धिरेव श्रूयते इति। परन्तु अत्र देव आ लयः इति तत्र लिङ् श्लेषण इति धातोः घञ् प्रत्यये लयः इति रूपं भवति, आङ् इत्युपसर्गपूर्वः। अत्र सूत्रद्वयस्य प्राप्तिः वर्तते। एकम् अकस्सवर्णे दीर्घः इति एकं सूत्रं, द्वितीयम् ओमाङ्गोश्च इत्यपरं सूत्रम्। अकः सवर्णे अचिपरे दीर्घः भवति, अतः देवालयः। एवम् ओमाङ्गोश्च इत्यपि एकं सूत्रं वर्तते। ओमि आङ्गिचात् परे पररूपमेकादेशः भवति। अत्र अकस्सवर्णे दीर्घः इत्यनेन दीर्घः भवति वा, ओमाङ्गोश्च इति सूत्रेण पररूपं भवति वा इति प्रश्नः।
अकस्सवर्णे दीर्घ इति सूत्रं परं वर्तते। अतः अकस्सवर्णे दीर्घ इति सूत्रेण सवर्णदीर्घ एव भवतु इति चेत् न, ओमाङ्गोश्च इति सूत्रम् अन्तरङ्गम्। तत्र परनित्यान्तरङ्गापवादानाम् उत्तरोत्तरं बलीयः इति परिभाषया परापेक्षया नित्यं, नित्यापेक्षया अन्तरङ्गम्, अन्तरङ्गापेक्षया अपवादः बलवान् भवति इति उक्तम्। अत्र सवर्णदीर्घविधायकं सूत्रं यद्यपि परं, तथापि तस्यापि प्राबल्यं कस्य अस्ति इति चेत् ओमाङ्गोश्च इति सूत्रस्य वर्तते। कथम् ओमाङ्गोश्च इति सूत्रम् अन्तरङ्गम् इति चेत् प्रतिपदविधानत्वात्। ओमाङ्गोश्च इति सूत्रेण यत् पररूपं विधीयते तद् प्रतिपदविधि, पदं प्रतिपदं स्वीकृत्य तस्य विधानं क्रियते। अतः प्रतिपदविधानत्वात् ओमाङ्गोश्च इति सूत्रस्य अन्तरङ्गत्वं प्राप्तं। तर्हि अन्तरङ्गे किं कर्तव्यम्? अन्तरङ्गत्वात् पररूपमेव कर्तव्यम् इत्यापतितम्। अतः पररूपे देवालयः इत्येव सवर्णदीर्घः न स्यात् खलु इति चेत् न। अत्र उच्यते सम्प्रमुग्धः असम्प्रमुग्धः इति किञ्चित् वर्तते। ओमाङ्गोश्च इति सूत्रं यत्र सम्प्रमुग्धः आकारः वर्तते तत्रैव प्रवर्तते। अकस्सवर्णे दीर्घः इति सूत्रं यत्र असम्प्रमुग्धः आङ् इत्युपसर्गः वर्तते तत्रैव प्रवर्तते। सम्प्रमुग्धः असम्प्रमुग्धः इत्यस्य कः अर्थः इति चेत् यदा आङ् इत्युपसर्गेण सह अन्यस्य वर्णस्य सन्धिः जातः अस्ति तदानीं सः वर्णः सम्प्रमुग्धः इति कथ्यते। यथा इदानीं शिव एहि इति वर्तते। शिव आ इहि, आकार इकारयोर्मध्ये एकारः गुणः जातः, अयम् एकारः सम्प्रमुग्धः इति कथ्यते। तदानीं तस्मिन् आकारे, तत्र विद्यमाने आकारे परे ओमाङ्गोश्च इति सूत्रस्य प्रवृत्तिः। अतः शिवेहि इति पररूपे रूपं भवति। यदा तु असम्प्रमुग्धः आकारः अग्रे दृश्यते तदानीं सवर्णदीर्घः इति काचित् व्यवस्था शास्त्रकारैः कल्पिता वर्तते। अत्र अन्यदपि प्रमाणम् अस्माभिः द्रष्टुं शक्यते। तत्र हरदत्तः अद्य आगतः इत्यादौ सवर्णदीर्घेणैव इष्टे सिद्धे अन्यद् न कर्तव्यमिति ओमाङ्गोश्च इति सूत्रे एवं उक्तवान् अस्ति। अद्यागतः इति सवर्णदीर्घ एव युक्तः। आगतः इत्यत्रापि यद्यपि आङ् इति उपसर्गः वर्तते तर्हि अत्रापि ओमाङ्गोश्च इति सूत्रेण पररूपं कर्तव्यं स्यात्। परन्तु तत्र सवर्णदीर्घेणैव इष्टः सिद्धः इति हरदत्तः कस्मिंश्चित् ग्रन्थे एवम् उक्तवान्। अतः अत्र तु आलयः इत्यत्र तावत् असम्प्रमुग्धः एव आकारः वर्तते इत्यतः देवालयः इत्यत्र सवर्णदीर्घः एव भवति। अकस्सवर्णे दीर्घः इति सूत्रेण सवर्णदीर्घः एव भवति इति अत्र उक्तम्। एवं शिक्षक इति कश्चन शब्दः वर्तते। तत्र शिक्ष उपादाने इति धातुः सः। शिक्षकपदेन अत्र छात्रः उच्यते वा अथवा आचार्यः अध्यापकः उच्यते वा इति कश्चन प्रश्नः भवति। तत्र शिक्ष उपादाने इति धातुः वर्तते इति कृत्वा विद्योपादानार्थकः अयं शिक्षधातुः। विद्यायाः उपादाता स्वीकर्ता यः भवति सः शिक्षकः इति। तर्हि विद्यायाः स्वीकर्ता छात्रः एव खलु भवति। अतः शिक्षकः भवति छात्रः इति एकः अर्थः। एवं गुरुरपि अन्यः अर्थः वर्तते। तत्र अध्यापकार्थे लोके शिक्षकपदस्य प्रसिद्धिः वर्तते। तत् कथम् इति चेत् तत्र शिक्षधातोः निच् प्रत्ययं यदा कुर्मः प्रेरणार्थे, निच् प्रत्ययात् ण्विल् प्रत्यये निच् प्रत्ययात् ण्विल् प्रत्यये शिक्षकः इति अर्थात् विद्याग्रहणाय छात्रस्य प्रेरकः यः भवति सः अध्यापकः शिक्षकः पदेन कथ्यते इति द्वितीयः अर्थः। अन्यः शिक्षकः इति पदस्य प्रयोगः शिक्षाध्यायी इत्यस्मिन् अर्थेपि क्रियते। अर्थात् शिक्षारूपनामकं ग्रन्थं यः अधीते तस्यापि शिक्षकः इति प्रयोगः। शिक्षधातोः तत्र क्रमादिभ्यो वन् शिक्षा इति शब्दात् क्रमादिभ्यो वन् इति सूत्रेण वन् प्रत्ययः क्रियते। वन् प्रत्यये तावत्
अकादेशे शिक्षकः इति रूपम् अत्र सङ्गच्छते इति उक्तम्। अतः शिक्षक इति शब्दः त्रिषु अर्थेषु वर्तते इति अत्र विशेषः। एवम् अन्योपि विषयः अत्र सः प्राध्यापकः इति कश्चन विषयः वर्तते। सः प्राध्यापकः सहकारी इति। तत्र सः शब्दः अस्माभिः बहुत्र लोके प्रयुज्यते एव। अयं सः शब्दः साक्षात् प्रभृतीनि च इति सूत्रेण गतिसंज्ञां प्राप्नोति। साक्षात् प्रभृतिगणे सः शब्दस्य पाठात् अस्य क्रियायोगे गतिसंज्ञा वर्तते। अतः क्रियायोगसद्भावात् केचन कृत्प्रत्ययाः अपि अत्र दृश्यन्ते। यथा इदानीं सः करोति इति सहकारी, एवं सः चरति इति सहचरः। एतेषु सर्वेष्वपि क्रियायोगयुक्तः अयं सः शब्दः अस्माभिः द्रष्टुं शक्यते। यत्र क्रियायोगः एव नास्ति तत्र सः शब्दो तत्रापि सः शब्दः प्रयुज्यमानः अस्माभिः दृश्यते। यथा इदानीं सः प्राध्यापकः, सः सचिवः, सः मन्त्री, एवं सः निर्देशकः इत्येतेषु सः शब्दस्य प्रयोगः अत्र दृश्यते। तर्हि अत्र आधुनिकैः अस्माभिः अत्र विद्यमानस्य सः शब्दस्य कः अर्थः वर्णनीयः इति चेत् तत्र सः इत्यस्य सहायकः इत्यर्थः अस्माभिः उपवर्णनीयः भवति। सः प्राध्यापकः नाम सहायकः प्राध्यापकः, सः प्राध्यापकः। सः सचिवः इत्यस्य सहायकः सचिवः, सः सचिवः इत्यर्थः अस्माभिः अत्र द्रष्टुं शक्यन्ते। इत्येते अर्थाः अत्र द्रष्टुं शक्यन्ते इति अत्र एते शब्दाः परिसमाप्ताः। एतद्विषये ये केचन प्रश्नाः सन्ति चेत् अवश्यं भवन्तः प्रष्टुमर्हन्ति। आचार्य, यत् भवान् उक्तवान् प्रार्थयति इति सम्यक् नास्ति, तो तत् शब्दम् अहं दृष्टवान् बहुषु ग्रन्थेषु, पुराणेषु अपि विद्यते। प्रार्थयामि, प्रार्थयति इति वा? प्रार्थयति, आं, प्रार्थयति अपि मिलति, प्रार्थयामि इति अपि मिलति। सः हर्षप्रयोगः, परन्तु शास्त्रमर्यादया तथा साधयितुं न शक्यते इति। इदानीं किं पतिशब्दः यथा वर्तते, पत्ये इत्येव रूपं, पतिस्समास एव इति सूत्रेण पतिशब्दस्य घिसंज्ञायां पत्ये इति रूपं भवति। परन्तु तत्र रामायणे अस्माभिः दृश्यते, रामाय रामभद्राय रामचन्द्राय वेधसे रघुनाथाय नाथाय सीतायाः पतये नमः। पतये इत्यपि श्रूयते। वस्तुतः तत्र घिसंज्ञा अस्ति चेत् पत्ये इति रूपं वक्तव्यं, परन्तु पतये इति प्रयुक्तं, सः आर्षप्रयोगः इति वक्तव्यं। शास्त्रमर्यादया तु प्रार्थके इत्येव साधु। अवगतं वा महोदय? आं, तर्हि वयमपि प्रयोगं कर्तुं शक्नुमः खलु? यतोहि साधुः वर्तते खलु। आर्ष प्रयोगः इत्युक्ते तत् साधु, तस्य साधुत्वं तत्र प्रमाणितं भवति। वयं कर्तुं न शक्नुमः। ऋषिक्तत्वात् तत् साधु भवति। वयं तु न ऋषयः। न, वयं नवीनं न निर्मामः, किन्तु तत्र शब्दस्य प्रयोगम् अनुसृत्य वयमपि कर्तुं शक्नुमः खलु। तत्र शब्दस्य तद् यथा अस्ति आचार्यः, न कर्तुं शक्यते। आर्षप्रयोगः एव भवति, अस्माकम् अधिकारः नास्ति। तदर्थमेव धर्मनियमः इति पूर्वम् उक्तं किल। प्रयोगनियमः, स्वरूपनियमः इति नियमद्वयं स्वीकृत्य व्याकरणशास्त्रं प्रवर्तते। अतः अन्यत्र उक्तम् इति कृत्वा अस्माभिः, नाम कालिदासेन उक्तमपि अस्माभिः तथा स्वीकर्तुं न शक्यते। अयं कश्चन शिष्टाचारः। एवं असाधुशब्दानामपि द्वारम् अस्माभिः स्वीक्रियते इति तात्पर्यं भवति, एवं क्रियते चेत्।
अग्रे महोदय, प्रज्वलेति इत्यस्य निजन्तं रूपं कथं भवति तर्हि? तत् प्रज्वालयति भवति किल? न भवति प्रज्वलयति इत्येव निजन्तं रूपं तत्। एवम् अस्ति। ज्वलधातुः चुरादिगणे एव पठ्यते। चुरादिगणे अस्ति। आम् आम् अस्तु। एवं प्रज्वालयति न भवति वा? न भवति आचार्य, प्रज्वालयति न भवति। न भवति। न भवति तदेव। किन्तु बहुत्र शृणुमः प्रज्वाल्य सम्प्रज्वाल्य पठामः अपि पठितमपि न भवति इति साधु। क्षम्यतां न श्रुतं महोदय। महोदय बहुत्र पठितमपि पठामः अपि दीपं सम्प्रज्वाल्य इति रूपम्। अत्र कथं प्रसक्तिः रूपस्य न जाने। विद्वांसः लिखन्ति, अहं बहुत्र पठितवान्। तद् शास्त्रमर्यादया तु प्रज्वलय्य इत्येव साधु भवति महोदय। कदाचित् शास्त्रग्रन्थेषु वा दृष्टं स्यात्, तदानीम् आर्षप्रयोगः इति वक्तव्यं। सूत्रेण शास्त्रेण यदि शब्दस्य निष्पत्तिः, तदानीं प्रज्वलय्य इति शब्दः। धन्यवादः। तरुणाचार्य, आमाचार्य। अत्र धर्मनियमः इत्यत्र आमां स्वरूपनियमः नाम माने नियमः इत्यस्य तात्पर्यं शब्दस्वरूपे नियमः तदेव किल? आमामाचार्य। एवं अर्थात् अत्र धर्मनियमः इत्यत्र स्वरूपनियमः एवं प्रयोगनियमः इति नियमद्वयं व्याकरणशास्त्रम् अनुष्ठितम्। अत्र विरोधः नास्ति किल? आचार्य क्षन्तव्यः सम्यक्। नाम स्वरूपनियमं प्रयोगनियमं च इति नियमद्वयं धर्मनियमः इति पदम् अनुशास्ति। आमामाचार्य। तत्र प्रयोगनियम उभयनियमस्यापि अथवा नियमस्यापि श्रुतिः उदाह्रियते। आम् नाम ब्राह्मणेन न म्लेच्छितवै म्लेच्छो एषः यत् अपशब्दः इति प्रयोग नियम विषयकः। नाम अयं श्रुतिविशेषः। एवं स्वरूपविषयः यः श्रुतिविशेषः तत् तामिन्द्रो मध्यतो वक्रम्य व्याकरोत् ह्यस्तनपाठे आसीत् किल? व्याकृत वाक् उद्यते। व्याकृतत्वं तु साधुत्वपरम्। साधूनेव प्रयुञ्जीत इति यत् तस्य ज्ञापिका इयं श्रुतिः इति। तर्हि साधुत्वं तद्भवति
अनादित्वे सति अर्थप्रत्यायकत्वम् एवं गव्यादीनां तु अनादित्वम् अस्माभिः न स्वीक्रियते अस्माभिः नाम वैयाकरणैः अथवा वैदिकैः न स्वीक्रियते इत्यादि विचारः नाम वैयाकरणानां पक्षः एव मया अत्र प्रतिभागिनां कृते स्पष्टीक्रियते तत्र भवतां वैमत्यं नास्ति किल नास्ति नास्ति प्रतिभागिनां तु स्पष्टता भवेत् इति कृत्वा मया एतत् नाम निवेद्यते तथा च ज्ञानं नाम स्वरूपं शब्दस्वरूपं शब्दस्वरूपे नियमः अन्यः शब्दप्रयोगे नियमः इति एवं किल तत्र अन्यत् एवमासीत् तत्र व्याकरणं शब्दः व्याकरणम् एवं व्याकरणं सूत्रम् व्याकरणं शब्दः व्याकरणम् इति तथा उक्तमस्ति वा कुत्र अस्ति तत् तथा पस्पशे अस्ति पस्पशे वर्तते वा तथा शब्दः व्याकरणं तु अवगम्यते सूत्रं व्याकरणम् इति चेत् अनन्तरं कस्य सूत्रं व्याकरणम् इति अनन्तरं शङ्का भवति वाणि अतः एव व्यपदेशवद्भावेन भवति इति उक्तं राहोश्रः इत्यादिकम् परन्तु तदनन्तरं शङ्का एवं भवति किल नाम राहोश्रवत् बोधः भवति तत्र शङ्का नास्ति व्याकरणम् इति चेत् केवलं व्याकरणसूत्रमेव ब्रह्मसूत्रं तु न भवति किल अध्यक्षः कुप्येरन् किल महाबलेश्वरः सूत्रं व्याकरणं नाम विशेषितं भवेत् तथैव भवेत् किल तत्र अतः इत्येव षष्ट्यर्थः न उपपद्यते इति पूर्वं शङ्का कृता तर्हि व्याकरणस्य सूत्रम् इति उक्तत्वात् तत्र व्याकरणं नाम अष्टाध्यायी स्वीक्रियते तदेकदेशं सूत्रं तत्र अवयवी अवयवभावसम्बन्धः व्याकरणं नाम अष्टाध्यायी इति चेत् जैनव्याकरणं न भवति वा तत्र आपिशलादीनां तु यत् व्याकरणं वर्तते तत्र कति अध्यायाः सन्ति कस्यापि ज्ञानं नास्ति यतः शास्त्रकारैः एवं निर्णयः कृतः वर्तते यथा वेदः अनादिः तथैव व्याकरणम् अनादि इति व्याकरणं तु तत्र ब्रह्मणः उद्भूतम् इति तत् प्रासङ्गिकं तत् यदा वेदस्य उद्भवः नाम उद्भवो नाम वेदस्य ईश्वरात् वा अस्मादपि भवतु उच्चारणरूपेण निःश्वासरूपेण वा उच्छ्वासरूपेण वा उद्भवः यदा भवति तदानीमेव तदङ्गरूपाणामपि उद्भवः भवति इति सर्वशास्त्रसम्मतं भवति व्याकरणं विना वेदस्य अर्थावगमः न भवति किल वेदस्य वा मीमांसायाः वा नाम यानि च अङ्गानि तत्र श्रुतानि भवन्ति सर्वेषामपि अनादित्वं तु स्वीकृतमस्ति अनादित्वं तु तत् सर्वसम्मतमस्ति अतः एतत् स्पष्टे उक्तमस्ति वा
अन्ये केचन प्रश्नाः सन्ति चेत् बहु सरलतया भवता इदानीम् एतत् अत्यन्तम् उपयोगी भवति। ये च अपशब्दाः अस्माभिः प्रयुज्यन्ते यथा प्रार्थयामि इत्यादि आम् अस्माभिः प्रयुज्यन्ते। इदानीं तत्र जागरणम् इदानीम् अस्माभिः प्राप्तमस्ति। अन्ते कश्चन तत्र जागृतिः इति अस्ति किल, तत्र स्टिपा निर्देशः न भवितुमर्हति वा? कुत्र जागृतिः जागृतिः तु पदं इति प्रतिपादितं। जागृति जागृति तत्र तु धातुनिर्देशे एव इक्ष्तिपौ धातुनिर्देशे एव भवति। तदेव धातुनिर्देशे जागृतिः भवितुमर्हति किल। भावे तात्वर्थप्रधानः शब्दः जागृतिः आमामाम् तद् भवितुमर्हति वा न वा? जागृतिः इति स्वरूपं लभ्येत आचार्य, परन्तु यस्मिन् अर्थे इदानीं वयं सः अर्थः नोपलभ्यते। समर्थं जागृति इति तत्स्वरूपं न शक्नोति। भूधातोः भवतिः इति उच्यते किल स्थिपा निर्देशेन। तत्र भवतिः इत्यस्य भूधातुः इत्यर्थः। भवतेरः इत्यादि सूत्रेषु भूधातुः अप्रत्ययः। भूधातुः इति नार्थः, भवनम् इत्यर्थः। धात्वर्थः एव भवति किल। रविः किञ्चित् परिशीलयामः। मम सन्देहः वर्तते, मम किमपि सन्देहः अवगतः आचार्य। पुनः परिशीलनं कर्तव्यं। अनेन नाम तरुणेन अहं जागरितः, अत एव नो चेत् अयं प्रश्नः न भवामि। अस्तु, अन्येषां केषाञ्चन अन्येषां प्रश्नाः क्रियन्ते। दीक्षिता मेडम किमपि किञ्चित् यः व्याकरणं पठति स केवलं साधु शब्दान् एव प्रयोगं शक्नोति वा? शब्दान् प्रयुज्यते चेत् नाम वक्तव्यं तु भवति किल यदिदम् असाधु इति। एवं यः व्याकरणं यः पठति स एव साधुशब्दान् प्रयुङ्क्ते इति नास्ति। तथा साधुव्याप्तिरेव नास्ति। व्याकरणं येन पठन्ति तेपि साधुशब्दं प्रयोक्तुं नास्ति एव। कः विचारः उक्तः इत्युक्तौ तत्र ज्ञानपूर्वकं प्रयोगः कर्तव्यः इति। शब्दव्युत्पत्तिं ज्ञात्वा प्रयोगं कुर्युः इति। ज्ञाने पुनः प्रयोगे उभयत्रापि तात्पर्यं रक्षन्तः एतद् वाक्यं कथितवन्तः। अयं नार्थः अन्ये एतत् कर्तुं न शक्नुवन्ति इत्यादि। प्रयोग केवल प्रयोगस्य धर्मजनकत्वम् इति न, ज्ञानपूर्वकप्रयोगस्य धर्मजनकत्वम् इति केवलं तत्र प्रतिपादितम्। यदि अपशब्दप्रयोगः वैयाकरणः करोति चेदपि दोषः एव सः। तत् तेषां प्रश्नानाम् उत्तरं प्रायः मया दत्तम्। अत एव किल वैयाकरणाः एवं निरूपयन्ति, अपशब्दानामपि वाचकत्वं विद्यते। एवम् आम् अपशब्दानाम् अस्ति इति अङ्गीक्रियते। समानायाम् अर्थगतौ शब्देन अपशब्देन च तत् व्याकरणशास्त्रस्य एकं वैशिष्ट्यं किल। नाम तेषामपि शब्दानां समानं वाचकत्वं तु अभिलक्ष्यते। परन्तु
धर्मापादनं तु केवलं साधुशब्दानामेव। एवम् एवं साधुशब्दः। इदानीं वाचकत्वं नाम किं तत् कथयन्तु, अर्पितायाः प्रश्नः। अर्थबोधनसामर्थ्यम् इति अर्थं वाचकः नाम इदानीं बोधकः इति स्वीकुर्मः सम्प्रति। तर्हि बोधकः शब्दः भवति, बोध्यः अर्थः भवति। बोधके शब्दे विद्यमानः धर्मः बोधकत्वम् इति। तद् बोधकत्वम् इति धर्मः केषु केषु शब्देषु अस्ति? केवल साधुशब्देषु एव बोधकत्वधर्मः अस्ति वा, अपशब्देषु अपि अस्ति वा इति प्रश्ने सति वयं तु ब्रूमः शब्देषु अपि बोधकत्वधर्मः अस्ति, अर्थात् वाचकत्वधर्मः अस्ति, अपशब्देषु अपि अस्ति इति। साधुशब्देन यदा अर्थः बोध्यते तदा एव धर्मोत्पत्तिः इति एकं वैशिष्ट्यं वैयाकरणानां मते इति। वाचकः शब्दः भवति, वाच्यः अर्थः भवति, वाचके शब्दे विद्यमानः धर्मः एव वाचकत्वम् इति एवं रूपेण अर्थात् विवरणम्। अपशब्द वाचक शब्दयोः आचार्यः नाम वाचकः अपशब्दः इति नाम सा कल्पना न। वाचकः नाम सः बोधकः इति। सः अपशब्दोऽपि भवितुमर्हति, साधुशब्दोऽपि भवितुमर्हति। यः अर्थं कथयति स सर्वोऽपि वाचकः शब्दः। अर्थं कथयितुं यस्मिन् शब्दे सामर्थ्यमस्ति सः वाचकः एव। इदानीं गौः इत्यपि वाचकः एव, अर्थं कथयितुं समर्थः। कौ इति शब्दः अपि वाचकः एव, परन्तु संस्कृते कौ इति पदम् अपशब्दः इति कथ्यते। एतावता कौ इत्यनेन अर्थबोधो न भवति इति तु नास्ति खलु। तर्हि अर्थं बोधयितुं यादृशशब्दः वा प्रयुज्यते स सर्वोऽपि वाचकः शब्दः इति वक्तुं शक्नुमः। वाचकः साधुशब्दः भवेत् इत्यपि नास्ति, असाधुशब्दः अपि वाचकः भवितुमर्हति। अन्ये प्रार्थयति इति रूपम् असाधुरेव इति उक्तं, परं निच्चीकृते तस्मिन् अर्थे न भवेत्, निच् अर्थे भवेत्, परं निच्चीकृते प्रार्थयति प्रार्थयते इति रूपद्वयमपि भवितुमर्हति किल? तत्र भवितुमर्हति, परन्तु इदानीं यस्मिन् अर्थे वयं प्रयोगः भवति प्रार्थयति इत्यस्य साक्षात् प्रार्थनां करोति इत्यर्थे यदस्ति तत्र प्रार्थयति रूपम् असाधु, प्रार्थयते इति कर्तव्यमिति। समानः प्रश्नः तर्जधातोः विषये अपि भवितुमर्हति। तर्जयति इति भ्वादिगणे विद्यमान तर्जति इत्यस्य रूपं तर्जयति इति निजन्ते भवितुमर्हति। तर्जयति इति रूपं नैव भवति इति वयं न वदन्तः स्मः, परन्तु यमर्थं लक्ष्यीकृत्य अस्माभिः प्रयोगः क्रियते किल, इदानीं तर्जनं भवति, तत्र इदानीं तर्जयति इति न भवति इति समानरूपेण प्रार्थयति इत्यत्रापि अर्थात् चिन्तनं कर्तव्यमिति। अस्तु, धन्यवादः। यद्यपि बहुनाधीशे नाम सकलस्य स्थाने शकलं वक्तुं शक्नुयात् किल, यः त्रुटिः करोति ईश्वरः तु न। यदि व्याकरणस्य अध्ययनं न करोति तर्हि सः तथा भवद्भिरुक्तं तथा वैपरीत्यं कुर्यात्। अधिकाधिक अध्ययनं कर्तव्यं, तत्र सर्वाच तत्र त्रुटिः निवारणीया इति तात्पर्येण उक्तम्। अवश्यमेव हि अस्माभिः अपि दोषाः क्रियन्ते एव। अधिकाधिक दोषपरिमार्जने अस्माकं गतिः भवेत् इति दृष्ट्या किञ्चित् मम प्रश्नः अस्ति। गीतायां प्रज्वालितो ज्ञानमयप्रदीपः इति वाक्यमस्ति किल, एवं तत्तु आशप्रयोगः वा? स तु आशप्रयोगः एव, आर्षप्रयोगः एव, परन्तु प्रज्वालितः इति अर्षप्रयोगानाम् अपि साधुत्वम् अस्माभिः चिन्तितमेव। ज्वलधातोः घञ् प्रत्ययं कुर्मः चेत् ज्वालः इति रूपं भवति। प्र उपसर्गपूर्वक ज्वलधातुः घञ् प्रत्यय प्रज्वालः इति रूपं जातं।
तदस्य संजातं तारकादिभ्य इतच इति सूत्रेण इतच प्रत्ययः एकः क्रियते स तद्धित प्रत्ययः तथा प्रज्वालः अस्य संजातः इति प्रज्वालितः इति प्रज्वालो नाम प्रज्वलनक्रिया इत्यर्थः भवति तदा तत् संजातः अस्य इति प्रज्वालितः ज्ञानमयप्रदीपः इति रूपेण वयं तत्र दुःखितः इत्यादि प्रयोगमपि पश्यामः किल तत्र दुःखम् अस्य सञ्जातम् इति दुःखितः मुद्रितः इति प्रयोगः अपि कदाचित् क्रियते तत्र कश्चित् तादृश मुद्रधातुः नास्ति मुद्रा अस्य सञ्जाता इति मुद्रितः इति इतच प्रत्ययेन एतादृश प्रयोगान् निर्वहामः परन्तु सः आर्षप्रयोगः अस्माभिः नैव कर्तुं शक्यते इत्यपि न वस्तुतः प्रज्वालित इति शब्दः लौकिक साधनैः एव अस्माभिः इदानीं साधितः परन्तु प्रयोगवेलायाम् इदं ज्ञानं भवेत् ज्वालितः इति अनेन क्रमेण व्युत्पाद्य अहं प्रयोगं कुर्वन् अस्मि इति तथा सति धर्मः अस्तु धन्यवादः एवं सम्यक् प्रश्नः तत्रस्थं मीत्वं वार्तिकेन वा इति लिखितमस्ति खलु वार्तिकमस्ति अतः प्रज्वलयति प्रज्वालयति इति रूपद्वयमपि भवति अनुपसर्गाद् वा इति तत्र न ज्वल फल मल नानाम् अनुपसर्गात् वा इति यत्र लिखितमस्ति अनुपसर्गात् इति पठितम् उपसर्गरहितः जलधातुः पठ्यते चेत् विकल्पः उपसर्गसहितः अस्ति चेत् विकल्पः नास्ति नास्ति नित्यं तत्र मितां ह्रस्वः इति ह्रस्वो भवति अस्तु एवं रूपेण व्यवहारे प्रयुज्यमानेषु शब्देषु शब्दापशब्दविवेकः महता प्रयासेन कर्तव्यः वर्तते यदि अत्र जिज्ञासवः सन्ति ते शब्दान् जानीमहे पुनः भाषापाकः इति केचन स्क्रीन् शेर् कुर्वन्तः सन्ति कृपया तत् केन्सल् क्रियताम् साधुशब्दान् जानीमहे शब्दान् जानीमहे इति पुस्तकं वर्तते एतादृशाः प्रायः 500 शब्दाः तत्र शब्दाः तत्र दत्ताः सन्ति येषां विषये शब्दार्थविवेकविचारः कृतः एवं भाषापाकः इति संस्कृतभारत्या रचितानि पुस्तकानि अपि सन्ति साधुशब्दान् प्रयुञ्ज्महे इति पुस्तकमपि वर्तते शुद्धिकौमुदी इति बहूनि पुस्तकानि एतद्विषये प्रणीतानि सन्ति इति शक्यम् अहं वाट्सप् ग्रूप् मध्ये तेषाम् उल्लेखं करिष्यामि भवतां प्रकोष्ठे एव सन्ति तत् आन्लैन् द्वारा क्रेतुं शक्नुवन्ति धन्यवादः महोदय लाभाय भविष्यति महान् लाभः प्रश्नाः सन्ति तर्हि पृच्छन्तु अन्यथा च उपसंहारामः अस्तु श्वमिदं धन्यवादः पुनः भवतु तरुणाय धन्यवादाः वितीर्यन्ते कार्यक्रमेऽस्मिन् उपस्थाय अस्मान् उद्बोधितवान् अत्र ये भवेताः सन्ति भवद्भ्यः सर्वेभ्यः अपि धन्यवादाः वितीर्यन्ते श्वः कक्ष्या भविता सायं 6:00 तिलकाचार्याः कश्चन कक्ष्यां निर्वर्तयन्ति यथा पूर्वं वयं काले समुपस्थिताः भवेम मङ्गलाचरणपुरस्सरं कार्यक्रमं सम्प्रति समापयामः वाक्यकारं सररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्म्यमुनित्रयम् येनाक्षरतमाम्नायमहेश्वरात् व्याकरणोक्तं तस्मै प्राणिनये नमः
तथा वारुणी वृष्टिः समीचीनम् आमां वर्धता अभिवर्धत समीचीनं समीचीनम् एवम्। अस्तु आचार्य। শিব ভালো তো কোথায়